श्री हरे नमः श्री हरे नमः श्री हरे नमः। जय जानीकांत स्मरण जय जय राम राम। ஸ்ரீயப்பதியான சீதாராமுடைய பூர்ண நிகழ்வு விசேஷம் தான் நடந்து வரக்கூடிய சவணியத்தில் ஸ்ரீமத் வால்மீகி ராமாயணம் மூலப்பாராயணத்தில் நம்ம யுத்த காண்டத்தில் போன தடவை பூர்த்தி பண்ணது வந்து 33வது சர்க்கம் வரைக்கும் பூர்த்தி பண்ணியிருக்கோம். 34வது சர்க்கம் ஆரம்பிக்கணும். ஸ்ரீமத் வால்மீகி ராமாயண யுத்தகாண்டே சதுஸ்त्रिंशः सर्गः। श्री हरे नमः श्री हरे नमः श्री हरे नमः। जय जानीकांत स्मरण जय जय राम राम। चतुस्त्रिंशः सर्गः। रावण निश्चयकथनम् अततां जात संतापां देन वाक्येन मोहितां सस्माह्लादयामास पृथिवीं चौरिवाम्बसा ततस्तस्य हितं सख्यः चिकीर्षन्ते सखी वचः उवाच काले कालज्ञा स्मितपूर्वाभिभाषिणी वत्सहेयम् अहं गत्वः तत्वाक्यम् हसिते क्षणे निवेद्य कुशलं रामे प्रतिच्छन्न निवर्तितं न हि मे सममानाय निरालम्बे विहायसि समर्थगतिमन्वेतुं पवनो गरुडो अपि वा। एवं प्रोणां तां सीता तसरमं पुनरब्रवीत् मधुरं श्लक्ष्णया वाचा पूर्वं शोकाभिपन्नया समर्थगगनं गन्तुमपि वा त्वं रसादलम् अवगच्छम्य कर्तव्यं ते मदन्तरे मत्प्रियं यदि कर्तव्यं यदि बुद्धि स्थिरादव ज्ञातुमिच्छामि तं गत्वा किं करोदिति रावणः स हि मायाबलः क्रूर रावणः शत्रुरावणः मां मोहयति दुष्टात्मा पीडमात्रेव वारुणे लज्जापयति मां नित्यं मत्सार्पयति छासकृते राक्षसिभिः सुघोरमिति घोराभिर्या मां रक्षन्ति नित्यशः त्वत्विघ्ना शङ्किता चास्मि न स्वस्तम च मनो मम तद्भयाच्चाहम् उद्विग्ना अशोकवणिकां गता या हि नाम कदा तस्य विनिश्चितमभावे यद्भवेत् निवेदयतः सर्यतः सर्वं तत्परो मे स्यात् अनुग्रहः सात्येवं प्रभृतिं सेदं सर्व वल्गभाषिणी उवाच वदनं तस्याः स्पृशन्ति बाष्पविक्लवं येषते यत्यभिप्रायस्तथा गच्छामि जानकी गृह्य शतर अभिप्रायम् उभावृत्तं च पश्यद्माम् एवमुक्त्वा तदा गत्वा समीपं तस्य रक्षसः शुश्रावगदितं तस्य रावणस्य समन्त्रिणः सा श्रुत्वा निश्चयं तस्यः निश्चयज्ञः दुरात्मनः पुनरेव गमद्क्षिप्तम् अशोकमणिकां तदा सा प्रविष्टा पुनस्तत्र तदर्श जनकात्मजां प्रतीक्षमाणां स्वामेव दष्टपद्माम् इव श्रियं तां तु सीता पुनः प्राप्तं सर्वं वल्गुभाषिणीं परिष्पज्य सुस्निग्धं तदोच्चः स्वयमासनम् इहासीना सुखं सर्वम् आख्याहीर्मदतत्पदः क्रूरस्य निश्चयं तस्य रावणस्य दुरात्मनः एवमुक्तत्तु तत्सर्वः श्रीसरमा सीतया वेपमाणया हरितं सर्वमाचष्ट रावणस्य समन्त्रिणः जनन्य राक्षसेन्द्रोपये त्वन्मोक्षात्तम बृहत्पशः अभित्यनच्च वैदेहि मन्त्रिपुत्रेण बुबुद्धः दीयतामम् अभिसत्सत्यमणिजन्त्राय मैथिलिः निदर्शनं ते पर्याप्तं जनस्थाने यदद्भुतं लङ्घनं च समुद्रस्य दर्शनं च हनुमदः वदं च रक्षसां यत्ते कः कुर्यान् मानुषो भुवि। एवं स मन्त्रिवृत्तेन मात्रा च बहुभाषितः न त्वाम् उत्सहते मोक्तम् अर्थमर्थपरो यथा मोत्साहत्यं मृदो मोक्तम् यद्देः त्वामिति मैथिली सामर्थ्यस्य नृशंसस्य निश्चितोह्येष वर्तते तदेश निश्चिता वृत्तिर्लोभात् उपस्थिता वयं सक्तस्त्वां मोक्तुम् अनिरस्तस्तु संजिके राक्षसानां च सर्वेषाम् आत्मनश्च वदेन हि निहत्य रावणं संख्ये सर्वदा निषिधैः शरैः प्रतिनिष्यति रामस्त्वाम् अयोध्याम् अस्ते क्षणे एतस्मिन्नन्तरे शब्दवेदि शब्दं समाकुलः सुतवानरसैन्यानां कम्पयन् तरणीतलं सत्त्वा तद्वानरसैन्यशब्दं लङ्कागता
राक्षसराजनृत्या अष्टभोजसा दैन्य परिचेष्टाः शयेन पश्यन्ति तपस्य दोषैः इत्याशय श्रीमद्रामायणे वाल्मीकि आदिकाव्ये चतुर्विंशतितम संहितायां युद्धकाण्डे रावणनिश्चयकथनं नाम 34 सर्गः। श्री हरि नमः श्री हरि नमः श्री हरि नमः। जय जानकीस्मरण जय जय राम राम। 35 सर्गः। माल्यवत्तोपदेशः देनसङ्गविमिश्रेण पेरिशब्देन नादिता उभयाधिः महाबाहो रामपरपरञ्जयः तं निनादं निशां याद रावण राक्षसेश्वरः मुहूर्तं ध्यानमास्ताय सचिवान् आप्युदैक्षत अददान सचिवस्तत्र सर्वानाभाष्य रावणः सभां सन्नादयन् सर्वाम् इत्युवाच महाबलः जगत्सन्तापनक्रूरः आकर्षयन् राक्षसेश्वरः तरणं सागरस्यापि विक्रमं बलसंशयं यदुक्तवन्तो रामस्यः भवन्तस्तन्मया श्रुतं भवतश्चाप्यहं वेत्मि विद्ये सत्यपराक्रमान्। तूष्णीकानीक्षत अन्योन्ययुद्धः नाम विक्रमं ततस्तु स महाप्राज्ञः माल्यवान् नाम राक्षसः रावणस्य वशस्वत्वा इति मातामहो अपरवित् विद्यास्वमी विनीतोऽयो राजराजन्नयानुकः स शास्त्रे चिरम् ऐश्वर्यम् अधिनिश्च कुरुते वशे सन्ततानो हि कालिनः निगृह्णंश्चारिभिः सह स्वभक्षवर्तनं कुर्वन् महदैश्वर्यम् अश्नुते ईयमानेन कर्तव्यराज्ञा सन्ति समेन च न शत्रुम् अवमन्येत ध्यायान् पूर्वेदविग्रहं तन्मह्यं रोचते सन्तुष्टरामेण रावण यदत्तम् अभियुक्तः स्पृशेदा तस्मै प्रदीयतां यस्य देवर्षिः सर्वे गन्धर्वाश्च जयैषिणः विरधर्मागमस्तेन सन्दिस्ते तेन रोचतां उत्सृजत् भगवान् भक्षो त्वावेव हि पितामहः सुराणाम् असुराणां च धर्माधर्मो सतताश्रयो धर्मः श्रूयते पक्षो शमराणां महात्मनाम् अधर्मरक्षसां पक्षो असुराणां च रावण धर्मवहे प्रसते अधर्मं ततः कृतम् अमुत्युगम् अधर्मो प्रसस्ते धर्मं ततस्तिक्तदृश्यः प्रवर्तते तत्त्वयाचरद अलोकान् धर्मः विनिहतो महान् अधर्मप्रगृहीतश्च तेनास्मत्ते बलिन परे स प्रसादात् वृत्तस्ते अधर्मो अहिर्प्रसते हिनः विवर्तयति पक्षं च सुराणः स्वभावनः विषयेषु असक्तेन यत्किञ्चित् कराकारिणा त्वया कृष्णम् अग्निकल्पानाम् उद्वेगो जनितो महान् तेषां प्रभावो दुर्दर्शः प्रदीप्तैव भावगः तपसा भाविदात्मानो धर्मस्यानुग्रहे ततः मुख्ये जगते यजन्त्येते नित्यं तैस्ते विचार्यः जह्वत्यग्निश्च विधिवत्ते वेदं चौच्चैरधीयते अभिभूयच्च रक्षंसि ब्रह्मघोषानुदैर्यन् विश्व अभिवितृता सर्वः स्तनयुक्तोष्णगे कृष्णाम् अग्निकल्पानाम् अग्निहोत्र समुत्थितः आदित्य रक्षतां तेजो धूमो व्याप्य दिशो दश तेषु च देशेषु पुण्येष्वेव दृढव्रतैः सर्जमाणां तपस्तेवं सन्धापयति राक्षसान् देवतानव यक्षत्यः गृहीतश्च वरस्तया वानरवृक्षः गोला महाबलः बलवन्त इह गम्यः वर्जन्ति दृढविक्रमाः उत्पादयन् विविधान् दृष्टः घोरान् बहुविधांस्तदा विनाशम् अनुपश्यामि सर्वेषां राक्षसामहं पराभिस्तरिता घोरः मेघाः प्रतिभयङ्कराः शोणितेन अभिवशन्ति लङ्कां मुष्णेन सर्वतः तदनं वाहनानां च प्रवदन्त्य अस्त्रविभिन्नवः प्रजातस्ता विभिन्नाश्च न प्रभान्ति यदा पुरा जाला गोमा यवो गोत्राः भाष्यन्ति च सुवैरवं प्रविश्य लङ्कामनिशं समवायांश्च कुर्वते कालिः पाण्डरे दन्तैः प्रसन्त्या अकर्तस्थिताः श्रियः स्वप्नेषु पुष्पन्त्य गृहाणि प्रतिमाभाष्य च गृहान् बलिकर्माणि स्नान पद्यो
पर्युपमुञ्चते स्वराघोषि प्रजायन्ते मूषिका नकुलेषु च मार्जारद्विभिः सार्धं सुकरः सुनकैः सह किन्नरा राक्षसैश्चाभिः समीक्ष्यमानुषैः सह पाण्डररक्तपातस्थः विहङ्गा कालचोदितः राक्षसानां विनाशाय कपोता प्रसरन्ति च वीचिकूचेति भाष्यन्त्यः सारिका वेश्मसु स्थिताः वदन्ति कृदिताश्चाभिः निर्जिता कलहैषिणः पक्षिणश्च मृगासर्गे प्रत्यादित्यं स्तुतन्ति च हरहरः विकटपुण्डः पुरुषः पुष्टपङ्कलः कालो गृहाणि सर्वेषां काले काले अन्ववीक्षते अन्यानि दुष्टानि निमित्तानि उत्पतन्ति च विष्णुं मन्यामहे रामं मानुषं देहमास्थितं न हि मानुषमात्र असौ राघवो दृढविक्रमः येन वृत्तः समुद्रस्य ससेदः परमाद्भुतः पुरुषनरराजेन सन्तिं रामेण रावण ज्ञात्वा प्रदार्य सरदार्याणि क्रियताम् आयदिक्षमम् इदं वशस्तत्र निगत्य माल्यवान् परीक्ष्य रक्ष अधिपतिर्मवनत्पुलः अनुत्तमेषु तं पौरुषो बभूव दृष्टिं समवेक्ष्य रावणम् इत्याशि श्रीमद् रामायणे वाल्मीकिआदिकविचर्विशेषं संहितायां युद्धकाण्डे माल्यवत्तोपदेशो नाम पञ्चविंशः सर्गः। श्री हरि नमः जय जानकीकान्तस्मरणं जय जय राम राम। षट्त्रिंशः सर्गः। पुरद्वाररक्षा तत्त्वमाल्यवद वाक्यं हितमुक्तं दशाननः स न वशयति दुष्टात्मा कालस्य वशमागतः स बद्ध्वा प्रकृतिं वक्त्रे घोरतस्य वशमागतः आमाशब्दपरिवृत्ताक्षः माल्यवन्तम् आदाप्रवृत्ते हितबुद्ध्यः यद्दाहितं अथ परुषमुच्यते परपक्षं प्रविश्यैव नैरश्रोत्रं गतं मम मानसं प्रबलं रामं वेगं सह मृगाश्रयं समर्थमञ्जसख्येन त्यक्तं पित्रा वनालयं रक्षसां ईश्वरमां च देवतानां भयङ्करं धीनं मां मञ्जसख्येन ह्यहीनं सर्वविक्रमैः वीरत्वेषेण वा शङ्केः पक्षपातेन वा रिपो त्वयाहं परुषान्युक्तः परमोत्साहनेन वा भगवन्तं पतस्तं हि परुषं क्व अभिदास्यति पण्डितः शास्त्रतत्त्वज्ञ विना प्रोत्साहनात्रिभोः आनयच्च मनाच्छेदं तत्त्वहीनामिव श्रियं किमर्थं प्रति दास्यामि हि राघवस्य भयादहं प्रथमवानरकोटिभिः स सुग्रीवं स लक्ष्मणमपश्चात् कश्चित् अहोविस्तं राघवो निगतं मया द्वन्द्वे यस्य न तिष्ठन्ति दैवताञ्जलि सञ्जिके न स कस्मात् रावणयुक्तः वयमाहारयिष्यति कुतः वज्येयम् अप्येयं नयेयं तु न मेयं तु तस्य चित्त एष मे सहज स्वभावदुरतिक्रमः। यदि तावत् समत्र च स्वेदर्भद्रो यदृच्छयः रामेण विस्मयः स्व अतः येन ते वयमाहुतं सदुः तीर्थार्णवं रामः सह वानरसेनया प्रतिजानामि ते सत्यं न जीवन् तदीयास्यति एवं प्रमाणं संवृत्तं रुष्टविज्ञाय रावणं व्रीडितो माल्यवान् वाक्यं नोत्तरं प्रत्यपद्यत चिन्तयन् मनसा तस्यः दुष्कर्म परिवागजं पावनाशयति ह्यलं स्वस्य राष्ट्रस्य राक्षसे दयाशिषाच्च राजनं वर्तयित्वा यदर्जितं माल्यवान् अभ्यनुज्ञातजहामस्वं निवेशनं रावणस्तु सहामात्यः मन्त्रयित्वा विमृश्यच्चः लङ्कायाम् अदलां वृत्तिं कारयामास राक्षसः स यादिदेशपूर्वस्यां प्रहस्तमत्वारि राक्षसां दक्षिणस्यां महावीर्य महापार्श्वमहोदरौ यादिदेशमहाकाय राक्षसैर्बहुभिर्वृद्धौ। राम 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 राम। पश्चिमायां मधोद्वारे पुत्रमिन्द्रजितं तदा व्याधिदेशमहामायं बहुभिः राक्षसे ददम उत्तरस्यां परत्वारि व्याधिश्य शुभसारणौ स्वयं चात्र भविष्यामि मन्त्रिणस्तु तानुवाचः राक्षसं तु विरूपाक्षं महावीर्यपराक्रमं मध्यमे हस्ता आवयत् गुल्मे बहुभिः सह राक्षसैः एवं विधानं लङ्घायाः कृत्वा राक्षसपुङ्गवः कृत्यकृत्यं विवात्मानं मन्यते कालचोदितः प्रसर्जयामास ततत्स मन्त्रिणो विधानमाख्याप्य वरस्य पुष्कलं जयाशिषामन्त्रिगणेन पूजितो विवेशश्चान्तपुरम् अन्तपुरं वृत्तिमन्महत् इत्यस्य श्रीमद् रामायणे वाल्मीकि आदिकाव्ये चतुर्विंशतिः संहितायां युद्धकाण्डे पुरद्वाररक्षा नाम षट्त्रिंशः सर्गः। श्री हरि नमः जय जानकीकान्तस्मरणं जय जय राम राम।
सप्तत्रिंशः सर्गः रामगुल्मविभागः नरबाणराजः तौसश्च कपिः जाम्बवान् वृक्षराजश्च राक्षसश्च विभीषणः अंगदवालिपुत्रश्च सौमित्रिः सर्वकविः सुषेण सहदा यादौ महिन्दत्विदयेव च अजो गवाक्षकविजः नलो अद पणसस्तदा अमित्रवशीयमप्राप्तः समवेद समर्थयन् इयं स लक्ष्यते लङ्कापुरी रावणपालिता सासुरौरगबन्धर्वे अमरेरपि दुर्जया कार्यसिद्धिं पुरस्कृत्य मन्त्रयत्तम विनिर्णये नित्यं सन्निहितो क्षत्र रावणराक्षसादिकः तथा तेषु प्रवाणेषु रावणापरच अब्रवीत् वाक्यमप्राप्य पदवत् पुष्करार्थं विभीषणः अनल सर्वस्यैव सम्पादिः प्रहसस्तदा तत्त्वा लङ्कां ममात्मात्या पुरीं पुनरिहागताः वत्वा सगुणैः सर्वे प्रविष्टा च रिवर्बलं विधानं विहितं यस्तः तत्रस्था संवस्थिताः संविधानं यदा हस्ते रावणस्य तदात्मनः राम तत्प्रवदत् सर्वं यादातत्येन मे शृणु पूर्वं सहस्रसबलः द्वारमासात्य तिष्ठति दक्षिणं च महावीर्य महापार्श्वमहोदरौ इन्द्रदत्त पश्चिमद्वारं राक्षसैर्बहुभिर्वदः पट्टसासि धनुष्मद्भिः सोलमद्गरपाणिभिः नानाप्रहरणैः शूरैः आवृतः रावणात्मजः राक्षसानां सहस्रैस्तु बहुभिः शस्त्रपाणिभिः त्यक्तपरमसंयुक्तः राक्षसैर्बहुभिर्वदः उत्तरमनहरद्वारं रावणस्वयमास्थितः विरुवक्षस्तु महदा सोलमुद्गद्य धनुष्पदां बलेन राक्षसैः सात्वं मध्यमं गुल्ममास्थितः एतानेवं विधान् गुल्मां लङ्कायाः समुदीक्ष्यते वामः प्रतिभा सर्वे पुनः शीघ्रमिहागतः अजानं च सहस्रं तथा नाम अयदं पुरेः अया नाम अयदे च सात्रकोटिश्च रक्षसां विक्रान्तबलवन्तश्च संयुगेषु वाददायिनः इष्टराक्षसराजस्य नित्यमेधे निशाचराः एकैकस्मात्र युद्धार्थे राक्षसस्य विभाषाम्पदे परिवारसहस्रम् उपतिष्ठते एतां प्रवृत्तिं लङ्कायां मन्त्रिभक्ता विभीषणः एवमुक्त्वा महाबाहो राक्षसांस्तान् आदर्शयत् लङ्कायां सचिवैः सर्वं कामाय प्रत्यवेद यत् रामं कमलपत्राक्षिम् इदमुत्तरम् अब्रवीत् रावणापरजः श्रीमान् रामप्रियचिकीर्षया विवेदन्तु यदा रावण प्रत्युज्यत षष्टिशतसहस्राणि तदा निर्यान्ति राक्षसः पराक्रमेण वीर्यसा सत्त्वगौरवात् शत्रुसाये अत्र तत्त्वः रावणस्य दुरात्मनः अत्र मन्यं न कर्तव्य रोषये त्वां न भीषये समत्वशशिवीर्येण सुराणामपि निग्रहे तद्भवंश चतुरङ्गेन फलेन महता वृतः युह्येदमाणानिगम निर्मदिष्यसि रावणापरजे वाक्यमेवं प्रवदि राघवः शत्रुणां दुदिघाताब्दम् इदं वचनमब्रवीत् पूर्वद् लङ्काय नीलवानरपुङ्गवः सहस्रपदयोत्तः स्यात् वानरैर्बहुभिर्वृतः अङ्गदः वालिपुत्रस्तु बलेन महदा वृतः दक्षिणे भारतं द्वारे महापार्श्वमहोदरौ हनुमान् पश्चिमद्वारं निवेद्य पवनात्मजः प्रविशत् प्रमेयात्मा बहुभिः कविभिर्वृतः दैत्यदानवसङ्गानां ऋषीणां च महात्मनां प्रकारप्रियः पृष्ठः वरदान महापरान्वितः परिक्रामदीयः सर्वान् लोकान् सन्धावयन् प्रजाः तस्याहं राक्षसेन्द्रस्य स्वयमेव वदेत्वतः उत्तरं नहरद्वारमहं सौमित्रिणा सह विविद्यापि प्रेक्ष्यामि सबलो यत्र रावणः वानरेन्द्रस्य बलवान् वृक्षराजश्च विद्यमान् राक्षसेन्द्र अनुजश्चैव गुल्मे भवतु मध्यमे अचैव मानुषं रूपं खाद्यं हरिभिराहवे येषा भवतः संज्ञानो युक्ते अस्मिन् वानरे बले वानर एव नश्चिक्नं स्वजने अस्मिन् भविष्यति वयं तु मानुषेणैव सप्तयोत्स्यामहे परान् अहमेष सह भ्रात्रा लक्ष्मणेन महोजसा आत्मनः पश्चिमश्चायं सः मम विभीषणः स रामः कृत्यसिद्ध्यर्थम् एवमुक्त्वा विभीषणं
सुवेरारोहणे वृत्तिं सकार मधिमान् मधिं रामणीयधरं दृष्टः सुवेरस्य गिरेस्तटं अतस्तराम महदाबलेन प्रच्छाद्य सर्वां पृथिवीं महात्मा प्रसृष्टरूप अभिजगाम लङ्कां दत्ता मधुं स अरिवदे महात्मा इत्यस्य श्रीमद् रामायण वाल्मीकि आदिकाव्ये चतुर्दश संहितायां युद्धकाण्डे रामगुल्म विभागो नाम सप्तत्रिंशः सर्गः। श्री हरे नमः श्री हरे नमः श्री हरे नमः जय जानिकान्तस्मरणं जय जय राम राम। अष्टत्रिंशः सर्गः। सुवेला आरोहणं सद्गर्ता सुवेलस्य मतिमारोहणम् अमृति लक्ष्मणानुगत रामः सुग्रीवमिदमब्रवीत् विभीषणं च धर्मज्ञम् अनुरक्तं निशाचरं मन्त्रक्तं च विधिज्ञं च लक्ष्मया परया गिरा सुवेलं साधु शैलन्त्रमिमवतादु सदिस्थितम् अत्यारोहामहे सर्वे वत्स्यामो अत्र निशामिमां लङ्कां चालुहयिष्यामः गृहे तस्य रक्षसः ध्येन मे मरणान्ताय प्रतापाय रुद्रात्मना येन धर्मो न विख्यातः न तद्वृत्तं कुलं तथा राक्षसस्य नीचया कृत्या येन तद्गर्हितं कृतं तस्मिन् मे वर्तते दोषः कीर्तितः राक्षसादमे यस्य अपराधान् नीचस्य वधं द्रक्ष्यामि राक्षसां येगो हि कृते पापं कालपाशवशं गतः एचेन आत्मा अपचारेण कुलं तेन विनश्यति एवं समन्त्रयन्नेव सक्रोध रावणं प्रति रामं सुवेलं रासाय चित्रसाणु उपारुहत्ते तष्टद लक्ष्मणश्चैनम् अन्तगच्छत् समाहितः स शरं चापमुद्यम्य स महद्विक्रमे रथः समन्तरोहत् सुग्रीवः सामर्थ्य स विभीषणः हनुमानाङ्गतो नीलः महेन्द्रो त्रिविध एव च अजोगवाक्षो गमयः शरभो गन्धमादनः फणसो कुमुदश्चैव हरो लम्बश्च योधपः जाम्बवाश्च सुषेणश्च ऋषभश्च महामतिः दुर्मुखश्च महातेजस्तथा शतबली कविः एते चान्यश्च बहवः वानरः शीघ्रगामिनः देवायुवेगप्रवणास्तं गिरिविचारिणः अत्यारोहन्तः सह सुवेलं यत्र रामः अद्यत्प्रदीर्घेण कालेन गिरिमारुह्य सर्वतः तत्रशुः शिखरे तस्यं विशत्तामेव के पुरीं तां सुखां प्रवरत्पारां प्राहारपरिशोभितां लङ्कां राक्षससम्पन्नः तत्रशु हरियोधवः प्राहारचय संसृज्यः तथा नीले तुषाचरैः तत्र सुस्थितः हरिषष्ठः प्राहारम् अपरं प्रथम ते दृष्ट्वा वानराः सर्वे राक्षसान् युद्धकाङ्क्षिणः मुमुचुर्विविधान्नादांस्तत्र रामस्य पश्यतः ततः अस्तम् अहमत् सूर्यः संत्यज्य प्रतिरञ्चितः पूर्णचन्द्रप्रदीप्तश्च क्षमा समपि वर्तते ततः स राम हरिवाहिनी पदेन विभीषणेन प्रतिनित्य सत्कृतः स लक्ष्मणः योधसंवृतः सुवेलवृष्टिः न्यवसत् यथा सुखम् इत्यस्य श्रीमद् रामायणे वाल्मीकि आदिकाव्ये चतुर्विंशतिसहस्रं संहितायां युद्धकाण्डे सुवेला आरोहणं नाम अष्टत्रिंशः सर्गः। एकोनचत्वारिंशः सर्गः। लङ्कादर्शनं तां रात्रिम् उषितास्तत्र सुवेले हरिपुङ्गवः लङ्कायां तत्पुरुषवीरः वनानि उपवनानि च समसंज्ञानि रम्याणि विशालानि आयतानि च दृष्टिरम्याणि ते दृष्ट्वा बभूवुर्जातविस्मयाः चम्पकाशोकपुन्नागसालतालसमाकुलः तमालवनसञ्जन्नः नागमाला समावृता किन्तालरजले नीभिः सप्तपर्णश्च पुष्पितैः तरभिः कर्णिकारश्च पाडलैश्च समन्ततः सुषभे पुष्पिताक्षश्च रदा परिगते द्रुमैः लङ्का बहुविधे दिव्ये यतेन्द्रस्य अमरावती विचित्रकुसुमभेदैः रक्तकोमलपल्लवैः सात्फलैश्च तथा नीले चित्राभिर्वनराजिभिः गन्धाद्यान् अभिरम्यानिः पुष्पाणि च फलानि च धारयन्त्याहमास्तत्र वसुनालीपमाणवाः तच्छैत्रसङ्गासमनोक्तं नन्दनोपमं हणम सर्वत्वं रम्यं शुशुभे षट्पदायुधं नद्योः गोयष्टिबहिर्विद्यमानश्च बर्हिभिः प्रथमफलप्रदानं च शुश्रूवणवणोद्यज्जरे नित्यमत्तविहङ्गानिः भ्रमराचरितानि च कोकिलाकुलचन्द्राणि विहङ्गाभिरुदानि च
तुङ्गराजापि गीतानि भ्रमरैः सेवितानि च कोणलाग कोण अलग विगुष्टानि सारसाभिरतानि च वेशुस्ते ततस्थानि उपवनानि च दृष्टा प्रमुदिता विरहस्त्यः कामरूपिणः तेषां प्रविशतां तद्गः बाणराणां महोजसं पुष्पसंसर्ग सरभिर्बभौ घ्राणसुभो अनिलः अन्यच्च हरिवीरणम युधां निष्क्रम्य योधवः सुग्रीवेन अप्रणित्यादा लङ्कां जग्मु पदागिनीम् चित्रासयन्त विहृतांश्च त्रासयन्त बृहत्पिबान् कम्पयन्तश्च तां लङ्कां नादिस्ते वरदाम्बराः कुर्वन्तस्ते महावेगां महिं चरणपीडितं रजश्च सपसैवोद्वं जगामः शरणोत्थितं वक्षासिंहा वराहाश्च महिषा वारणा मृगाः तेन शब्देन वित्रस्तः जपुर्वेदादिशो दश शिखरं तत्त्रिकोणस्य प्रांशो शैकमदिस्पृशं समद्पुष्पसञ्चन्दं महारजतसन्निभं सदयोजनविस्तीर्णं विमलं चारुदर्शनं लक्ष्मण श्रीमन् महच्चैव पुष्परामं शकुनैरपि मनसापि मधुरारोहमर्किं पुनः कर्मणा जनैः निर्विष्टा तत्र शिखरे लङ्का रावणपालिता सदयोजनविस्तीर्णा 30 सा पुरी गोवरैरुच्चैः पाण्डराम्बुदसन्निभैः काञ्चनेन च सालेन राजतेन च शोभिता प्रासादैश्च विमानश्च लङ्का परमभूषिता गरे इवादपापाये मध्यमं वैष्णवं पदं यस्यां स्तम्भसहस्रेणः प्रासादसमलङ्कृतः कैलासशिखरागारः दृश्यते कविवद्लिगन् चैत्यस्य राक्षसेन्द्रस्य बभुव पुरभूषणं ततेन रक्षतां नित्यं यः समग्रेण रक्ष्यते मनोक्षामकारणपदिमं पर्वते उपशोभितां नानाधातुविचित्रश्च उद्याने उपशोभितां नानाविहग संकुष्टं नानामृगनिषेवितां नानाकुसुमसञ्चन्नां नानाराक्षससेवितां तां समृद्धाप्तां लक्ष्मीवान् लक्ष्मणाग्रजः रावणस्य पुरीं रामददर्श सह बाणगीतां महागृहसम्पादां दृष्ट्वा लक्ष्मणपूर्वजः नगरीं अमरप्रज्ञः विस्मयं प्रापवीर्यवान् रामरत्नपूर्णां बहुसंविधानां प्रसादमालाभिरलङ्कृतां च पुरीं महायन्द्रक बाणमुख्यां ददर्श राम महदाबलेन श्री हरि नमः श्री जय ज्ञानगण इत्यस्य श्रीमद् रामायणे वाल्मीकि आदिकाव्ये शतविंशतिसहस्रं संहितायां युद्धकाण्डे गंगादर्शनं नाम एकोनचत्वारिंशः सर्गः श्री हरि नमः श्री हरि नमः जय जानिकान्तस्मरणं जय जय राम राम चत्वारिंशः सर्गः रावण सुग्रीवनियुद्धं तदा राम सुवेलाक्रम योजनद्वयमण्डलम् आरुरोह स सुग्रीवः हरियोधवसम्प्रतः श्रद्धामुहूर्तं तत्रैव दिशो दश विलोकयन् श्रीगोडशिखरे रम्ये निर्मितां विश्वकर्मणा ततस्सलङ्कां शून्यस्तां रम्यकाननशोभितां तस्यां गोवरशृङ्गस्तं राक्षसेन्द्रं दुरासितं स्वेदाचामरपर्यन्तं विजयश्छत्रशोभितं रक्तचन्दनसंलिप्तं रत्नाभरणभूषितं नीलजीमोदसङ्कासं हेमसञ्चादिविलाम्बरम् ऐरावतविशालनखैर उत्कृष्टगिनवक्षसं ससलोहितरागेन संवेदम रक्तवाससा सन्ध्यादपैर् संवेदम मेघराशिविवाम्बरे पश्यतमाणयन्त्राणां राघवस्यापि पश्यतः दर्शनात् राक्षसेन्द्रस्य सुग्रीवः समसोत्थितः क्रोधवेगेन संयुक्तः सत्येन च बलेन च अचालक्रात् अदोत्थाय पप्लवे गोपरस्थले स्थित्वा मुखत्वं सम्प्रक्ष्य निर्भयेन अन्तरात्मना तूर्णीकृत्य च रक्तक्षुषा तत्रक्षः स अब्रवीत् परुषं वचः लोकनाथस्य रामस्य सखादासु अस्मि राक्षसे न मया मोक्षे अत्युत्तमं पार्थिवेन्द्रस्य तेजसा इत्युक्त्वा सफलोत्पत्य पप्लवे तस्य चोपरि आकृष्य मकुडं चित्रं पादयामास तद्भुवि समीक्षदूर्णम् आयान्तम् आवभाष निशाचरः सुग्रीवस्तं परोक्षं मे येन क्रीव भविष्यसि इत्युक्त्वाय तं शुक्रम बाहुत्तम आक्षिपत्तले
अन्तरत्तम समुत्थाय बाहुभ्याम आक्षिपत् हरिः परस्परं स्वेदविदिक्त गात्रौ परस्परं स्वणितदिक्तदेहौ परस्परं कृष्णनिरुत्तचेष्टौ परस्परं साल्मलि किंसुकौ तद् साल्मलि किंसुकौ यथा अष्टप्रहारस्य तलप्रहारे अरत्रिकादिश्च खराक्रगादिः दौचक्रदुर्यत्तम असख्यरूपम महाबलबाणरराक्षसेन्द्रः तत्पालयत्तम कुसुमप्रवेखौ कालं शिरम गोपुर वेदिमत्यः तद्वीक्ष्य विनम्य देहो पादक्रमद्गोपुर वेदिलग्नौ अन्योन्यमाविच्य विलग्नदेहो द्रौपेदो साल निघादमध्ये उत्पेदुर्बोधल अस्पृशन्तौ स्थित्वा मुहूर्तमन्तो आविनिश्वसन्तौ आलिङ्क्य चावल्क्य च बाहुयोक्तैः संयोजयामासुदुराहवेदौ संप्रभयुक्तौ संचेदो सम्प्रति युक्तमार्गैः साधुलसिंहाकजालदर्पः गजेन्द्रबोधाविव सम्प्रयुक्तौ सम्पद्य साविच्य च दावरोऽब्जाम निवेदितुर्वै युगपत्तरण्याम् उद्यम्य चान्योन्यम् अधिक्षिपन्तः संचक्रमादे बहुयुक्तमार्गैः व्यायाम शिक्षाबल संप्रयुक्तः क्रमं जगपदराशु वैरौ बाणरवारणावैर्निवारयन्तः वरवारणावौ शिरेण कालेन च संप्रयुक्तः सचेरदुर्मण्डलमार्गमाशु द्वौ परस्परमासाद्य दत्तावन्योन्यसूदने वाचारौ विवे पार्श्वाद्यः वितस्तादे मुहुर्मुहुः मंडलानि विचित्राणि स्थानानि विविधानि च गोमुद्रिकाणि विचित्राणि गतप्रत्यागतानि च तिरस्येन गतान्येव तथा वक्रगतानि च परिमोक्षप्रहाराणां वर्जनं परिधावनम् आवित्रवणाम् आप्लवम् आस्थानं च सविग्रहं परावृत्तम् अपावृत्तम् अवधृतम् अवप्लुतम् अपन्यस्तम् यत्तमार्गे विशारदः तव संचेरदुरन्योन्यम वाणिरन्तश्च रावणः एतस्मिन् अन्तर्वक्षः वाणिरन्तश्च रावणः एतस्मिन् अन्तर्वक्षः मायाबलम् अदात्मनः आरत्तमुपसंवेदे चार्तात्तम वाणरादिभः उत्तपाद तथाकाशं जितकाशे जितक्रमः रावणस्तुत एवात्र हरिराजेन वञ्चितः अध हरिवरनाथः प्राप्तः संक्रामकीर्तिं निशिचरपतिमाजौ योजयित्वा श्रमेण नकणमदिविलासविशालं लङ्घयित्वा अर्कसूनुर्हरिवरगणमध्ये रामभस्मं जगाम इति स सवितृसूनुस्तत्र तत्कर्म तत्तः भवनगतिम् अनेकं प्राविशत् संप्रहृष्टः रघुवरनृपसूनुर्वर्तयत् वृत्तहर्षं करुमुखगणमुख्यैः पूज्यमानो हरीन्द्रः इत्याशि श्रीमद् रामायणे वाल्मीकि आदिकाव्ये चतुर्दशसहस्रं संहितायां युद्धकाण्डे रावणसुग्रीवनियुद्धं नाम चत्वारिंशः सर्गः। श्रीहरे नमः श्री नमः जय जानकान्तस्वामी जय जय राम राम। एकचत्वारिंशः सर्गः अङ्गदतुत्यम् तस्मिन् निमित्ताने दृष्ट्वा लक्ष्मणपूर्वजः सुग्रीवं सम्परिष्वज्य तदा वाचनम् अब्रवीत् असमन्त्र्य मया सात्तं दयितं साहसं कृतम् एवं साहस कर्माणि न कुर्वन्ति जनेश्वराः संशये स्थाप्य मां चेदं बलं च स विभीषणं कष्टं कृतमिदं वीरः साहसप्रिय इदानीं मां कृता वीरः एवं विधम् अचिन्तितं त्वयि किञ्चित् समापन्ने किं कार्यं सीदया मम वरदेन महाबाहो लक्ष्मणेन यवीयसा शत्रुघ्नेन च शत्रुघ्नः स्वशरीरेण वा पुनः त्वयि च अनागते पूर्वमिति मे निश्चिता मतिः जानतश्चापि देवी जम महेन्द्रवरुणोपम तत्त्वाहं रावणं विद्महे स्वपुत्रबलवाहनम् अवशिष्यच्च लङ्कायां विभीषणम् अथापि च वरदे राज्यमावेश्य चक्ष्ये देहं महाबलः
तमेव वादनं रामसुग्रीवः प्रत्यभाषत ददः पाज अपहर्तारं दृष्ट्वा राघव रावणमश्रयामि पदं वीर जानन पौरुषमात्मनः इत्येवं वादनं वीरम अभिमन्त्य स राघवः लक्ष्मणं लक्ष्मीसम्पन्नम् इदं वचनमब्रवीत् परिगृहोदकं सीतं वनानि फलवन्ति च पलगम संविभज्येवं व्यख्यतिष्ठेम लक्ष्मण लोहक्षयकरं भीमं वयं पश्याम् उपस्थितं निर्वहनं निबर्हणं प्रवीरणं रक्षबाणर रक्षसां पादश्च परुषा वान्ति कम्प्यते च वसुन्धरा पर्वताक्राणि देवन्ते पतन्ति धरणी दुरुहाः मेघः द्रव्यादसङ्काशः परुषः परुषस्तथा पुरुषस्वनः क्रूरं प्रवर्षन्ति मिश्रं शोणितबिन्दुभिः रक्तचन्दनसङ्काशः सन्ध्यः परमदारुण ज्वलश्च निबध्येतत् आदित्यात् अग्निमण्डलम् आदित्यम् अभिवास्यन्ति जनयन्तो महाद्वयं दीनः दीनस्परा घोरः वप्रशस्ता जगत्विजाः रजन्याम् अप्रकाशश्च सन्तापयति चन्द्रमः कृष्णरक्तांशु पर्यन्तो यदा लोकस्य संशये तस्मः रक्षो अप्रशस्तश्च परिवेशसुलोहितः आदित्यमण्डले नीलं लक्ष्मणः दृश्यन्ते न यदा वस्तुः नक्षत्रान् अभिवर्तते हिमान्तविमैव लोकस्य पश्य लक्ष्मणसंसदि काकः स्यानस्ततः वृद्धः सुनीचैः परिपदन्ति च शिवाश्चाभ्याशिवा वाचः प्रवदन्ति महास्मनाः शैलहेश्वरश्च वर्गश्च विमुक्तिः कविराक्षसैः भविष्यत्यावृता मांसशोणितकर्तमाः क्षिप्रमत्य दुरादर्शाम लङ्गां रावणबाधितम् अभियाम जवेनैव सर्वदा हरिभिर्कृता इत्येवं संवदन् वीरः लक्ष्मणं लक्ष्मणाग्रजः तस्मात् अवतारशीघ्रं पर्वताक्रान् महाबलः भवदित्यच्च धर्मात्मः तस्मात् शैलाच्च राघवः परहि परमदुर्दर्शं तदर्श बलमात्मनः सन्नह्यत्तु स सुग्रीवः कविराजबलं महत्कालज्ञ राघवकालिः संयुगायप्य चोदयत् अदकाले महाबाहो बलेन महदा वृतः प्रस्थितः पुरतः दण्डि लङ्गम् अभिमुखे सुग्रीवे तन्मे विभीषण सुग्रीवः हनुमान् जाम्बवान् नलः वृक्षराजस्तदा नीलः लक्ष्मणः चान्वयस्तदा तदपश्चात् सुमहति कृतनक्ष वणोपसां पश्चाद्य महतिं भूमिम् अणियास्य स्मराघवं शैलशृङ्गानि सदसः प्रवृत्तांश्च बहिर्गुहान् चक्रुः कुञ्जरप्रत्याः वानरा परवारणाः त्वद्दीर्घेन कालेन प्रातः रामलक्ष्मणौ रावणस्य पुरीं लङ्काम् आरोदुम् अरिन्तमम् पताकामालिनी रम्या उद्यान वनशोभितां चित्रवक्त्रां सुदुष्प्राभां वच्चप्राहारतोरणां रामस्वरभिः दुर्दशां रामवाक्यप्रचोदितः यदा निवेशं संविद्य न्यविशन्ति मनोकसः लङ्कायस्तुत्तरद्वारं शैलशृङ्गं विवर्णतम रामः सह निजो दण्डी विकोपच्च रुरोध च लङ्कामुपनिष्टविष्टश्च रामः दशरथात्मजः लक्ष्मणानुचरो वीरपुरीं रावणपालिताम् उत्तरद्वारमासत्य यत्र तिष्ठति रावणः नान्यो रामर्ति तद्वारं सामर्थ्यपरिरक्षितं रावणः अधिष्ठितं भीमं वरुणेनैव सागरं सायुधे रक्षितर्भीमे अभिगुप्तं समं ततः भवनाम त्रासचरणं पातालमिव दानभिः विन्यस्तानि च योधानं बहूनि विविधानि च ततस्सायुधजालानि तत्रैव गमनस्थानि च पूर्वं तद्वारमासाद्य नीलोहरिचमूपतिः अधिष्ठत्सहमैन्द्रिः त्रिदितेन च बीज्यमान् अङ्गददक्षिणद्वारं चक्रः सुमहाबलः वृषभेण गवाक्षेण गजेन कवयेन च हनुमान् पश्चिमद्वारं दरक्ष बलवान् कविः प्रमादे प्रकाशाब्जां च वीररण्यश्च सङ्गतः मध्यमे च स्वयं गुल्मै सुग्रीव समतिष्ठत सह सर्वैः हरिश्रेष्ठैः सुवर्णश्वसनोपमैः वानराणां तु शतत्रिंशत् बोध्यः प्रख्यातं भूयतपाः
निविष्ट्यपनिविष्टश्च सुग्रीवो यत्र बाणः शासनेन तु रामस्तः लक्ष्मणः स विभीषणः द्वारे द्वारे हरिणां तु कोटिकोटिस्पन्यवेशयत् पश्चिमेन तु रामस्य सुग्रीवः सहजाम्बवान् मधुरान् मध्यमे गुल्मिः तस्थः बहुबलानुगः देतः वानरसार्दूला सार्दूला इव दर्शिनः गृहेद्वः ध्रुवशैलाक्रान् दृष्टः युद्धाय दस्तिरे सर्वे विकृतलाङ्गूलाः सर्वे दंशानहायुधाः सर्वे विकृतचित्राङ्गः सर्वे च विकृतानना दशनागबलः केचित् केचित् दशगुणोत्तराः केचनाः सहस्रस्य बभूवस तुल्यविक्रमः सन्ति च औगबलाः केचित् केचित् च गुणोत्तराः अप्रमेयबलाचान्यः तत्रासन् हरियुधवाः अद्भुतश्च विचित्रश्च तेषामासीत् समागमः तत्र वानरसैन्यानः शलपाणा विवोद्यमः परिपूर्णम् इवाकाशं सञ्जन्येव च मेदिनी गङ्गाम् उपनिविष्टश्च सम्पदपृच्छमानः शतं शतसहस्राणः पृथक् रक्षवणौकसाम् गङ्गाद्वारान् उवाजग्मुर् अन्ये युद्धं समन्ततः आवृतच्च गिरिं सर्वस्तैः समन्तात् प्लवङ्कमिः आयुधानां सहस्रं च पुरीमदाम अप्यवर्ततः वानरबलवद्भिश्च बभूव क्रमपाणिभिः सम्प्रता सर्वतो लङ्का पुष्पवेशाभिवायुना राक्षसा निष्पर्यं चक्रः सहसापि निपीडितः वाणिर्वेगसङ्कासहे सक्रतुल्यपराक्रमः महाशब्द अभवत् तत्र बलौकस्य अभिवर्ततः सागरस्यैव मृग्नस्य यदा स्यात् सरलस्वनः स्वेदेन शब्देन महता सप्रहारा सदोरणा गङ्गा प्रसिद्धा सर्वः सशैलबलकारणा रामलक्ष्मणः गुप्ता च सा सुग्रीवेन च वाहिनी अभवदुर्दशधरः सर्वैरपि सुरासुरैः राघव सन्निवेश्यैवं सैन्यं स्वं रक्षसां वदे सामन्त्यमन्त्रिभिः सार्धं निश्चित्य च पुनः आनन्दर्यम् अभिप्रेक्षु रामयोगात् तत्त्ववित् विभीषणस्य अनुमतेः राजधर्मम् अनुस्मरन् अङ्गदं वाणितनयं समाहूयेदमब्रवीत् तत्र सन्ध्य दशग्रीवं ब्रूहि मद्वचनात् गवे लङ्घयित्वा ध्वनिं लङ्कां वयं त्यक्त्वा गतव्यदः राष्ट्रशीघ्रं गतैश्वर्यं मुमुक्षुराष्ट्रचेतनः विष्णुनाम देवदानं च गन्धर्वात्सं तदा नागानामद लक्षणम रक्तं च जचरीचरं यश्च भागं कृतं महत् अविलुप्तेन रक्षसः तस्य वामस्य संवृद्धः व्यष्टिरत्यदुरासदः द्रोणमध्य गदोदर्भः स्वयंभुवरदानजः यस्य दण्डधरस्ते अहं दाराहरणनश्यतः कण्ठधारयमाणस्तः गङ्गाद्वारे व्यवस्थितः पदवीं देवदानं च महर्षीणां च राक्षसः राजऋषीणां च सर्वेषां गमिष्यसि मजाहतः बलेन येन वै सीतां मायः राक्षसः नमः माम् अधिक्रामयित्वा त्वं गतवांस तत् विदर्शय अराक्षसन् इमं लोहमर्तास्मि निशिते शरैः न चेत् चरणम् अप्येषि मामुपादाय मैथिलीं धर्मात्मा राक्षसां श्रेष्ठः सम्प्राप्त अयं विभीषणः लङ्कैश्वर्यं ध्रुवं श्रीमाणयं प्राप्नोत्य कण्टकं हे राजमदन्मेनः वक्तुं क्षणभवेत् त्वयः सत्यं मूर्खसहायेन पापेन अविदितात्मना नित्यस्वपात्रितं कृत्वा शौचमालुक्य राक्षसा मत्सरैस्त्वं रणे सन्तस्ततः पूर्वो भविष्यसि यत्ता विशलोकस्तेन पक्षिवत्ता मनोजवः मम चक्षुष्पदं प्राप्य न जीवन प्रति यास्यसि रविमि त्वां हितमवाक्यं क्रियताम् औत्तदेहिकं सतुष्ट क्रियतां लङ्का जीवितं ते मयि स्थितम् एकैक सदुदारेयो रामेण पृष्ठकर्मणः जगामाकाशमाविश्य मूर्तिमानिव अभ्यवर्ते स अधिपत्य मुहूर्तेन श्रीमान् रावणमन्दिरं तदर्शासीनम् अभ्यक्रम रावणं सचिवैः सह ततस्तस्याविदूरे स विभत्य हरिपुङ्गवः तीर्थाग्नि सदृशस्य तस्याः दस्तावङ्गदखनकाङ्गतः तद्रामवचनं सर्वमन्यूना अधिकमुत्तमं सामर्थ्यं श्रावयामास निवेद्यात्मानम् आत्मना उदहं कौसलेन्द्रस्य रामस्य पृष्ठकर्मणः वालिपुत्राङ्गदो नाम यदि ते श्रोत्रमागतः आहत्वां राघव रामः कौसल्यानन्दवर्धनः
निष्पद्य प्रतीत्यस्व जसंस पुरुषो भव अंतस्मिन् स्वाम सहा माध्यम अपत्रत्यादिपान्तकम् यदत्यास्त्रयो लोकः भविष्यन्ति हदेत्वैः देवदानवयक्षाणां गन्धर्ववृकराक्षसां शत्रुमत्योत्तरिष्यामि त्वां ऋषीणां च कण्टकं विभीषणस्य चैष्पद्यं भविष्यति हदेत्वयि न चैत्य सत्कृत्य वैदेहीं प्रणिपत्य प्रदास्यसि इत्येवं परुषं वाक्यं प्रमाणे हरिपुङ्गवे आमस्य वशमापन्नः निशाचरगणेश्वरः पदस्य रोषतां रक्षशशास सचिवं सदा गृह्यतां जेष दुर्मेधः भद्यतां विधि इच्छासकृते रावणस्य वशं श्रुत्वा दीप्ताग्निसमतेजसः चक्रुहस्तं ततो गोरद्चत्वारो रजनीचरः ग्राह्यामास उदारयः स्वयमात्मानमात्मवान् फलं दर्शगिरं वीरः याददानवने तदा सदा न बाहुत्वये सप्तानादाय वदकानि व तासादं शैलसङ्कासम् उत्पपादाङ्गतस्तदा ये अन्तरिक्षात्ते मणिदूतास्तस्य वेगेन राक्षसः भूम निपतिता सर्वे राक्षसेन्द्रस्य पश्यतः तदा प्रासादशिखरं शैलशृङ्गमिवोन्नतं तदर्श राक्षसेन्द्रस्य बालिपुत्र तथा भवान् तत्पपाल तदा क्रन्दं दशग्रीवस्य पश्यतः पुरा हिमवद शृङ्गम वज्रिणेव विदारितम् पङ्क्तः प्रासादशिखरं नामः विश्राव्यतात्मनः विनद्यः स महानादम् उत्तपादविखायसम् यदेन राक्षसान् सर्वान् हर्षयंश्चापि वानराणां मध्ये तु रामपार्श्वमुपागतः रावणस्तु परं चक्रे क्रोधं प्रासाददर्शनात् विनाशदात्मनः पश्यन् निःश्वासं परमापवत् रामस्तु बहुविधर्षेर्नृणतद्भिः प्लवङ्कमिः वृधो रिभु पदाकाङ्क्षी युक्ता यैवाप्यवर्तते सुषेणस्तु महावीर्यगिरिगुणोपमो हरिः बहुभिः समृतस्तत्र वानरी कामरूपिभिः चतुर्द्वाराणि सर्वाणि सुग्रीववचनात् कविः पञ्चकामदुर्दश नक्षत्राणि चन्द्रमः देशमाक्षिहिनी सदं समवीक्ष्य वनौकसं लङ्काम् उपनिविष्टानां सागरं चापि वर्ततां राक्षसा विस्मयं जग्मस्त्रासं जग्मस्तथा वरे अवरेः समरदर्शात् अश्यमेव प्रवेदिरे प्रश्नं हि गाविभिर्व्याप्तं प्राकारपरिकारान्तरं तत्र राक्षसादिनः प्राकारं वानरीकृतम् आहागारं प्रकुर्वन्ति राक्षसा भयमोहिताः तस्मिन् महाभिषनगे प्रदत्ते कोलाहले राक्षसराजधान्यां प्रहृत्य रक्षां च महायुधानि युगान्तवादा इव संविचेरुः एतस्य श्रीमद्रामायणे वाल्मीकि आदिकाव्ये संहितायां युद्धकाण्डे अंगददुद्यम नाम एकचत्वारिंशः सर्गः श्रीहरिनमः जय जानकीकान्तस्मरण जय जय राम राम श्री हरे नमः श्री हरि नमः जय जानकीकान्तस्मरण जय जय राम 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 चत्वारिंशः सर्गः 42வது सर्गं चत्वारिंशः सर्गः युद्धारम्भः ततस्ते राक्षसास्तत्र रावणमन्दिरं विन्यवेदयन् पुरीं धृतं रामेण सकपाणिभिः दत्तं तनगरं सत्तः जातक्रोधः निशाचरः विधानं त्रिगुणं कृत्वा तासादं स अत्युरोहत स ततः सावृतं लङ्घम सशैलवनवाननाम् असङ्ख्यैः हरिकरैः सर्वतः युक्तकाङ्क्षिभिः सदृष्ट्वा बाणते सर्वः वसतां कपिलीकृताम् अथवा शवैरव्याः स्युरिति चिन्तापरो अभवत् स चिन्तयित्वा सुचिरं धैर्यमालम्ब्य रावणः राघवं हरियदंश ततः सायतलोचनः राघवसखसैन्येनः विदितो रामपुप्लवेः लङ्कां प्रदर्शकृत्तावैः सर्वतो राक्षसे कृतां स्वः दासरिलङ्कां चित्रपदागिनीं जगाम सहसा सीता इदं दूयमानेन चेतसा आत्मसा मृगशापाक्षी मत्कृते जनकात्मजा वीर्यते शोकसन्तप्ता कृशास्तण्डुलशायिनी वेद्यमानं सतर्मत्तः वैदेहीम् अनुचिन्तयन्
क्षिप्रम् आप आज्ञापयामास बाणरान् पृषतां पदे ये मुक्तित्ववचनः रामेण कृष्णकर्मणा सङ्घर्षमाणः प्लवकः सिंहनादे अनादिकिन् शिखरे विग्रामैनाम लङ्गम मुष्टिभिरेव वा इति स्मदग्रे सर्वे वनांसि हरियुतपः उच्चं जगिरिशङ्काणिः शिखराणि अवान्ति च तरुंश्चोत्पाद्य विविधांश तिष्ठन्ति हरियुतपाः प्रेक्षतो राक्षसेन्द्रस्य तानि अनेकानि भागशः राघव प्रियकामार्थं लङ्काम् आरुरुहुस्तदा ते ताम्रवक्रा हेमाव रामत्यः त्यक्तजीवितः लङ्काम् एव अत्यवर्तन्तः सारदालशिलायुधाः यत्र महि पर्वताक्रश्च मुष्टिभिश्च प्लवङ्कमः प्राकारारण्यानि अमन्तस्तोरणानि च परिघः पौर्यन्ति स्मः प्रसन्नसरलायुधः मांसवि पर्वताक्रश्च तृणैः हस्तैश्च वानराः तदसहस्रयुधाश्च वोडियुधाश्च वानरः वोडिशतयुधाश्चान्ये लङ्कामारुरुहुस्तदा काञ्चनानि प्रमृत्यनन्तः तोरणानि प्लवङ्कमः कैलास शिखरापाणि गोपुराणि प्रमथ्य च आप्लवन्तश्च गर्जन्तश्च प्लवङ्कमः लङ्कामताम् अभिधावन्ति महावारणसन्निभाः जयत्यतिबलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेन अभिमानितः इत्येवं घोषवन्तश्च गर्जन्तश्च प्लवङ्कमः अत्यधावन्ते लङ्काः प्राकारं कामरूपिणः वीरबाहो सुबाहुश्च अनश्च वनगोचरः निविष्ट्यास्ते प्राकारं हरियुतपः एतस्मिन्नन्तरे चक्रुः स्कन्धावादय निवेशनं कृत्वरमत्तो गुरुकुमुदः कोडिभिर्दशभिर्दुतः आवृत्य वनमस्तस्थौ हरिभिर्जितकाशिभिः साहाय्यार्थं तो तस्येत्तनिविष्टः प्रकसो हरिः मनसश्च महाबाहुर्वाणवे बहिर्दुतः दक्षिणमद्वारमाहल्य वीरः सदबलिकविः आवृत्य वनमस्तास्तव निवेशन्त्य कोडिभिर्दुतः सुषेणः पश्चिमद्वारं पदस्तारा पिता हरिः आवृत्य वनमस्तस्थौ षष्टिकोटिभिरावृतः वत्तरं चारमासत्य राम सौमित्रिणा सह आवृत्य वनमस्तस्थौ सुग्रीवश्च हरीश्वरः कोडाङ्गूलो महाकायो पवाक्षः भीमदर्शनः युधः कोट्यः महावीर्यः शस्तव रामस्य पार्श्वतः रक्षाणमविवेकनमधूम्रः शत्रुनिवर्तनः युधः कोट्या महावीर्यस्तस्तव रामस्य पार्श्वतः सम्नस्तस्तु महावीर्यः कदा पाणिर्विभीषणः युधः यत्तस्तु सजीवैस्तस्तः तत्र महाबलः गजो गवाक्षः यः शरभो गन्धमादरः सामन्ताद्य परिदावन्तः रजोक्षुर हरिवाहिनीं ततः कोपपरितः रावणराक्षसेश्वरः यज्ञानं सर्वसैन्यमध्यमम् आज्ञापयत्तदा एतच्छ्रुत्वा तदा वाक्यं रावणस्य मुखोद्गतं सहसा भीमनिर्घोषम् उत्कृष्टं रजनीचरैः ततः प्रचोदिता वेद्यसु चन्द्रापाण्डरपुष्कराः हेमकोणाहत भीमः राक्षसानां समन्ततः विनयदुश्च महाकोशः सङ्घः सदसहस्रशः राक्षसानां सुघोराणां मुखमारुतपूरिताः देवबुः सुगनीलाङ्गो सशङ्कः जजनीचरः यतिर्मण्डलसन्नद्धः सबालकः इवाम्बुधः निष्पतन्ति ततत्सैन्यः पृष्ठ रावणचोदितः समैः पूज्यमानस्य मेघा इव महोदधेः तदो वानरसैन्येन मुक्तो नादयशिरवन्ततः मणयपूरितयनः शशानप्रस्थकन्तरः सङ्गदन्दिभिः सङ्गुष्टः सिंहनादस्तनस्विनां प्रतिगच्छान्तरिक्षं च सागरं चैव नादिगन् उदानं बृह्निरिः साद्धं हयानं केशितैरपि तदा नाम निमिकोशश्च रक्षसां पादनिस्वरैः एतस्मिन्नन्तरे घोरः सङ्ग्रामः समवर्तते रक्षसामाणनं च तेदा देवासुरे पुराते ददाभिः प्रदीप्ताभिः शक्तिशूलपरस्परिः यजक्षबाणः घोरः कदिगन्तस्वविक्रमान् बाणराश्च महावीर्य राक्षसं चक्षुराघवे जयत्यति बलो रामलक्ष्मणश्च महाबलः राजा जयति सुग्रीव शब्दो महानभूत् राजञ्जय जयत्युक्त्वा स्ववनम् अहदां यतः अहदन्ततः यजक्षस्थाने रक्षंसि नखैतन्तश्च वेगितः राक्षसस्तु आबरे भीमः प्राहारस्तुता महीकदान्
पिण्डिवाडस्य गद्गश्चः सोलश्चैव यदारयज्ञ वानरश्चापि संवृत्तः पराकरस्तान् अहीगताः राक्षसान् पातयामासुः समाप्कृत्य प्लवङ्कमः स सम्प्रहारस्तमुलः मां च स्वर्णितगप्तमः रक्षसाममाणराणं च सम्बभूव अद्भुतो ममः इत्याशय श्रीमद् रामायणे वाल्मीकि आदिकाव्ये शतविंशतिसहस्रकं संहितायां युद्धकाण्डे युद्धारम्भ नाम त्रिशत्वारिंशत्सर्गः। श्रीहरे नमः श्री हरिः जय जानकान्तस्मरणं जय जय राम राम। त्रिशत्वारिंशत्सर्गः तन्तुयुद्धं कृत्यं ततः तेषां वानराणां महात्मनां रक्षसां सम्बभूवाद बलगोपसुधारणः देहैः काञ्चन प्रेरित ध्वजस्ताग्ने शिरोपमैः तदुश्चादित्यसङ्काशैः कल्पवशश्च मनोरमैः तैर्जय राक्षसा व्याघ्रः नादयुक्तो विशोदश राक्षसा भीमकर्माणः रावणस्य जयेशिनः वानराणामपि चमोर्दहति जयमिच्छताम् अत्यतावदतां सेनां राक्षसां कामरूपिणां वेदस्तुनन्दरे तेषाम् अन्योन्यम् अभिधावतां राक्षसा वानराणां च द्वन्द्वयुद्धम् अवर्तत अंगदेनेन्द्रचित्तसाद्धं वाणिपुत्रेण राक्षसः अंगदेनेन्द्रचित्तसाद्धं वाणिपुत्रेण राक्षसः अयुध्यत महादेजास त्र्यम्बकेन यतान्तकः प्रजङ्गेन च सम्पादय नित्यं दुर्मर्शनं रणे ऋतुमर्शने जम्पमाणिम् आरब्धो हनुमानपि वानरः सङ्गतः महाक्रोधो संगतः स महाक्रोधः राक्षसो रावणार्जः समर्प्य तीक्ष्णवेगेन नेत्रप्रेण विभीषणः धबलेन गजं साद्धं राक्षसेन महाबलः निगुम्बेन महातेज नीरो अभि समयुध्यत वानरेन्द्रस्य सुग्रीवः प्रकसेन समागतः संगतसमरे श्रीमान् विरूपाक्षेण लक्ष्मणः अग्निकेतश्च दुर्दर्शो रश्मिकेतश्च राक्षसः संस्तब्धः यज्ञोपस्थः रामेण सह संगतः वज्रमष्टस्थमैन्द्रः त्रिविधे नाशिनि प्रभः राक्षसाब्दं सुभोराब्दं कविमुख्यः समागतौ वीर प्रलवनः घोरः राक्षसो रणदत्तरः समर्प्य तीक्ष्णवेगेन नलेन समयुध्यत धर्मस्य वृत्तबलवान् सुषेण इति विश्रुतः स नित्यमानना सात्तमो अयुध्यत महाकविः वानरश्चापरे भीमः राक्षसेन अमरिः सह बन्धन समयो बहुधा युद्धाय बहुभिः सह तत्र सीतसमहत्युत्तम तुमुलं रामहर्षणं रक्षसां वानराणां च वीराणां जयमुच्यताम् हरिराक्षसदेहेभ्यः प्रबोधात् केशसात्फलाः शरीर संगाडवः प्रसुत्सु स्वोडितापगाः आजगानिंसचित्तवृद्धः वज्रेनेव शतक्षतः अङ्गदं तदया वीरं शत्रुसैन्यविदारणम् अस्य काञ्चन सुत्सङ्गं रथमशास्त्रं ससारथिं जगान समरे श्रीमान् अङ्गदः मेघवान् कविः संवादिस्थो त्रिविल्पाणिः प्रजङ्केन समागतः प्रजगान अस्मकर्णेन प्रजङ्गमरणमूर्धने जम्बमाने ततस्तस्तु ततशक्त्यः महाबलः विवेद समरे वृत्त हनुमन्तं स्थानान्तरे तस्यत्तं रथमास्थाय हनुमन्मार्गं प्रथममाद तलेदाश सपदेनैव रक्षसा अदनप्रदवन घोरो नलमिसो अप्यन्वदावद बलप्रदमनस्त्यासु पादयामास चक्षुषे भिन्नगात्रः सरिश्लिष्टः क्षिप्रहस्तेन रक्षसः प्रतिगानार्थे त्रिशृङ्गेन कमलं पश्चिम राजः भिन्नगात्रः सरिश्लिष्टः वृत्तत्वेन विभीषणः यत्रं कविया कृतः निजगान विभीषणः प्रसन्तमिद सैन्यः प्रकसमवानरादिकः सुग्रीवसन्तपर्वेण निर्विभेद चकारचः प्रवृत्य सर्वश्रेणः राक्षसर्वेमदर्शनं निजगान विरूपाक्षरेणैकेन लक्ष्मणः लक्ष्मीकेतस्य दुर्दश लक्ष्मीकेतस्य राक्षसः संतप्ना त्यक्तगोपस्थः रामं निर्विविधोशरैः तेषां सदर्णं रामस्तत्र शिराक्षरिशिरैः तस्तश्चेदः घोरे रक्ते शिरोममैः वज्रमुष्टस्थमैकणमुष्टिना निखरो रमेः प्रपादं सरस शास्त्रः पुराद्ध इव भूतले
दिवं वस्तु रणे नीलांचन जयं प्रभम निर्विभेद सरस्तिष्ठति हरेर्मेघं दिवां सुमान् प्रण सरसदे नानः शुक्रहस्तरसा तथा विभेद समरे नीलं निकुम्भप्रतिहास च तस्यैव रथचक्रेण नीरो विष्णुरिमा हरिमा हवे शिरश्चेदः समरे निकुम्भस्य च सारदेः वज्रासने समस्पर्शो त्रिविधः आख्य आसने प्रभम जगानः गिरिशृङ्गेनः मिषदां सर्वरक्षसाम त्रिविधम् आनदयन्तं तु नहायोदितमाहवे सर्वे आसने सङ्कासैः स विव्यादा आसने प्रभः शरीरे अधिमुक्तः त्रिविधः क्रोधमुच्यतः सालेन सस्मान् निजगान आसने प्रभम विद्युन्माणि रथस्तस्थुः सरहि काञ्चनभूषणैः सुषेणम ताडयामास धनागच्छ मुहुर्मुहुः तम रथस्तमादो दृष्ट्वा सुषेण वाणरोत्तमः गिरिशृङ्गेन महदः रथमासु न्यपादयत् राघवेन संयुक्तः विद्युन्माणि निशाचरः अवक्रम्य रथात्तोन्नं कदा बाणी क्षुधो स्थितः तदक्रोधसमाविष्टः सुषेणः हरिपुङ्गमः शिलमसु महदं गृह्य निशाचरम् अभिद्रवन्त् समापतन्तं कदया विद्युन्माणि निशाचरः रक्षस्य अभिजघानाशु सुषेणं हरिसत्तमं पदा प्रहारं घोरम् अचिन्त्य प्रभगोत्तमः तामशरं पादयामास दस्योरसि महामृते शिलाप्रहारा अभिहतो विद्युन्माणि निशाचरः निष्पिष्टहृदयो भूमौ गदासूर निपपादः एवं तैर्वाणरैः सूरैः सौरस्ते रजनीचरः त्वन्ते विपरीतास्तत्र दैत्यायव दिवौकसैः रक्ष्णैः खड्गैः गदाभिश्चः शक्तिरोमरपट्टसैः अभिमितश्च पिन्नश्च रतिः सङ्क्रामिकैर्हयैः निगदैः कुञ्जरैर्बद्धैस्तथा वानररक्षसैः चक्राक्षयुगदण्डश्च रक्ष्णैर्धरणीः संश्रितैः बभुवायोधनं घोरं गोमायुगणसङ्कुलं भवन्तान् समुद्वेद दक्षबाणरक्षसां हेमन्ते तुमुले तस्मिन् देवासुररणोपमे विदार्यमाणः हरिपुङ्गविस्तुतः शरासोणितदिग्धगात्रः पुनः सरसा समस्थितः दिवागरस्यास्तं मया विकाङ्क्षिणः इत्यस्य श्रीमद् रामायण वाल्मीकि आदिकाव्ये चतुर्विंशतिः संहितायां युद्धकाण्डे युद्धम नाम श्री चत्वारिंशत्सर्गः श्रीहरिः जय जानिकान्तस्मरणं जय जय राम राम चत्वारिंशत्सर्गः विषायुद्धं नित्यतां एव देशं ततः वानरक्षसां रविरस्तमं गदोराप्तिः प्रदत्ता प्राणहारिणी अन्यभक्तभैरणं घोरणं जयमुच्यतां संप्रावृत्ते संप्रवृत्तं विषायुद्धं ततः वानरक्षसां असिधिहरयः हरिश्चासीति रक्षसः अन्यं समरे भक्तस्य तस्मिंस्तमसि धारणे दहितारय जैः पदं विक्रमसीति च एवं सुतुमलः शब्दस्य तस्मिंस्तमसि शुश्रुवे कालकाञ्चनसन्नाः स तस्मिन् तमसि राक्षसाः सम्प्रादृश्यन्तशैलभ्यः तीर्थौषधीवनात्तैव तस्मिन् स्तमसि दुष्करः राक्षसः क्रोधमुच्चिताः परिवेदमहावेगः पक्षीयन्तं प्लवङ्कमान् देहयान् काञ्चनापीडान् गजांश्च आख्ये शिवभमान् आप्रत्य दशलैस्तीक्ष्णैः प्रेमगोपा यथा बाणराभरणः युध्यः अक्षोभयन् राक्षसीं चमं वज्रान् पदाघात् वचनो यत्रतान् चवर्षश्च पदंश्च पशुभिः क्रोधमुच्चिताः लक्ष्मणश्चापि रामस्थः शरीराशि विशोभमैः दृश्यानि रक्षांसि गौराचक्रतुः तुरङ्गकुलविध्वंस्तं रदनेमि समुत्थितं दुरोधः कालनेत्राणि इत्यतमतरणेन च वर्तमाने महाघोरे संग्रामे रोमहर्षणे दुरोधः महाघोरमध्यस्तत्र सुदशुश्रुः पदवेदी तदङ्गानां परमानं च निष्कणः सर्गवेण स्वनोन्मिदृशः सर्वपूर्वा अद्भुतोपमः अदनं स्थलमानानां राक्षसानां च निष्कणः तस्थलमाणनां च सम्पूर्वादुः
वादिदारुणः अनेमानिनो वेदश्च शक्तिशूलपरस्पतिः निगतिः पर्वताक्षश्च राक्षसी कामरूपिभिः तस्य पुष्पोपहाराय च तत्त्वसिद्धियुक्तं मे दिनि विज्ञेयनिवेशाच्च शोणिराशापगत्तमा सा बभुव निशाद्वरः हरिराक्षसवाहारिणी कालरात्रैव बोधानं सर्वेषां दरतिक्रमा ततस्ते राक्षसस्तत्र तस्मिन् तमसि दारुणे तस्मिस्तमसि दारुणे राममेवाप्यबद्धत्त ससृष्टा सर्ववृष्टिभिः तेषाम् आपदतां सप्तः पुत्राणाम् अपि गर्जतां तद्वत्यैव शब्दानां समुद्राणां सुसृष्टिभिः तेषां रामशरैषद्भिः षज्जघान् निशाचरान् निमेषान्तरमात्रेण शिरक्तिशिरोभूमिः यक्षसप्तस्य दुर्दशो महापार्श्वो महोदयो वज्रदंश महाकायस्तः शोभौ सुरसारणः तेज रामेण स्मारति सर्वे ममोस्तारितः युद्धदवसुधास्तब्धः सावशेषायुषो अभवन् भद्रकाञ्चनचित्रभिः शरीर अग्निशिरोभूमिः दशश्चकार विमलः प्रतिशश्च महाबलः रामनामाङ्किते बाणे व्याप्तमं तत्र रणमण्डलं रामनामाङ्किते बाणे व्याप्तमं तद्रणमण्डलं ये त्वञ्जराक्षसः भीमा रामस्याभिमुखः स्थिताः ते अभिनष्टः समासक्तपदं कायिक पावकं सुवर्णकुण्डे विष्णुः सम्मदद्भिः सहस्रशः बभूव रजनी चित्र अहङ्गत्यते दिवसारथि राक्षसानं च निर्दे हरिणपच्चाभिनिस्मरः सा बभूव निशा घोरः भोजघोरतरा तदा तेन सत्येन महता प्रवृत्तेन समन्ततः त्रिकोणकन्दरागिर्नः द्रव्याहरति वाचलः हरति वाचलः गोलाङ्गोलाः महाकायस्तमसा तुल्यवचसा स्वपरिष्वच्च बाहुभ्यां रक्षिकेन्द्र रजनीचरान् अङ्गदस्तरणे शत्रुनिघन्तं समुपस्थितः रावणेन निजगानासु सारथिञ्च हयानदि वर्तमाने तदा घोरे सङ्ग्रामे दुःखकारणे इन्द्रजित् तदं त्यक्त्वा हतास्वो हतसारथिः अंगदेन महाकायस्तत्रैवान्तरदीयतः तत्कर्मः वालिपुत्रस्य सर्वे देवा सहर्षिभिः दुष्टभो पुनर्नाहस्य पूजनार्थस्य दौर्जभो रामलक्ष्मणः प्रभावं सर्वभूतानि विदुर अदृश्य सर्वबोधनं यो अभवत्यदि देन तेन महात्मानं दृष्ट्वा प्रदर्शितं तदा प्रहृष्टकामयः स सुग्रीवभीषणः साधु सात्वतिनेतस्थः दृष्ट्वा शत्रु प्रदर्शितम् इन्द्रजित् तदा देनः निर्जितो भीमकर्मणः संजिखे वालिपुत्रेण क्रोधं चक्रे सुधारणं स अन्तर्ताडकतः पापो रावणीरणकर्षितः ब्रह्मदत्तवरो वीरः रावणी क्रोधमुच्यतः अदृश्य निषिदान बाणान् उमा च असनिवर्चसः स रामलक्ष्मणं चैव घोरैर्नागमयी सरैः विभेद समरे युत्कर्तः सर्वकार्येषु राक्षसः मामयाय समृद्धस्तत्रः मोहयेन्द्र राघवो युधि अदृश्य सर्वभूतानां घोरयोधि निशाचरः भवन्त सरपन्तेन प्रादुर् रामलक्ष्मणौ दौदनः पुरुषव्यक्रः गुप्तेनाशी विषयी सरैः स कथा निहतो वीरः तथा प्रेक्षन्तवानरः प्रकाशरूपस्तु यथा न शक्तस्थौ बाधितं राक्षसराजपुत्रः मायां प्रयुक्तं समवाजगाम प्रबन्धतौ राजसुधौ दुरात्मान् इत्याशे श्रीमद्रामायणे वाल्मीकि आदिकाव्ये षड्विंशतिसहस्रं संहितायां युद्धकाण्डे निशायुद्धं नाम चतुश्चत्वारिंशः सर्गः। श्री हरे नमः जय जानकी स्वामी जय जय राम राम। पंचचत्वारिंशः सर्गः। नागपाशबन्धः सदस्ते गतिम् अन्विच्छन् राजपुत्र प्रतापवान् तिदेशादिबलः नामो राम
विदेशादिबलो रामः दशः बाणविगतवान् स्वः सुषेणस्य दायादः नीलं च लवकर्षभम् अङ्गदं वाणिपुत्रं च सर्वं च तरस्मिनं गणतं जाम्बवन्तं च रसाणप्रस्थं महाबलं ऋषभं चषभस्कन्दम् आदिदेश परन्तपः ते सम्पृष्टा आर्यो भीमान् उत्यम्य पादवान् आकाशविवेश सर्वे मार्गमाणा यशोदश तेषां वेगवदं विवेगं विषुवीर्य वेगवत्तरैः अस्त्रवित्त परमास्त्रस्तुः वार्यामास रावणिः दे भीमवेगः हरिः नाराचः शतविग्रहः अन्धकारेण तत्रुषुर्मेघैः सूर्यमिवावृतं रामलक्ष्मणयोर्देवः सर्वदेहविदः शरान् समावेशयामास रावणिः समितिञ्चयः निरन्तर शरीरोधः प्रातः रामलक्ष्मणः कृत्ये नैत्रजिता वीरः पण्डगे शरतां गतैः तयो शतज मार्गेण स्वश्रावदिनं बहु तावबोधः प्रकाशेदः पुष्पित अभिवशुगौ पदपर्यन्त रक्ताक्षः भिन्नाञ्चनचयोपमः रामनिर्भ्रातः वाक्यम् अन्तत्ताण गतो अब्रवीत् युध्यमानम् आलक्ष्यम शक्ताभिः दशेश्वरः नष्टमासादितं पृष्ठमासादितं वापि न शक्त किं पुनर्जीवाम प्रावृत्तौ यशुजालेन राघवौ कङ्कपत्रिणः येष रोषफलितात्मः नयामि यमसाधनं ये मुक्तः धर्मज्ञ प्रादुर्रामलक्ष्मणः निर्विभेद शरीरवाणिः प्रजहर्ष ननादच भिन्नाञ्चनचयस्याम भिन्नाञ्चनचयस्यामो यस्पादिह विपुलं मदनः भूयो भूयः शरानुवराणः विसर्ज्य स महामृते पदमर्मसु मर्मुक्तः मज्जयन् निशितान् शरान् रामलक्ष्मणयोर्वीरः रणादच्च मुहुर्मुहुः तत्तत् सर्वन्तिनः तावो रणमुत्तनिः निमेषान्तरतां त्रेण न शेगतुर् पदः विभिन्नसर्वाङ्गः सरसल्याचिदा बुभौ तथा विव महेन्द्रस्य रज्जुमुक्तो प्रगम्बितौ तव सम्प्रचरितौ वीरः कर्मभेदेन हर्षदः निवेदतुर्महेश्वासः जगत्यां जगदीपदी तव वीरशयनः वीरः शयनः रुद्रोक्षितौ सर्वेष्टितः सर्वाङ्गौ आर्तौ परमपीडितौ न ह्यवित्तमं दयोर्गात्रः प्रभुवाङ्गुल अन्तरम नाग्निर्पिण्डं च नाग्निर्पिण्डं न चास्तव्यम् आहारात् अजिह्मगैः तप्तम् आहाराक्रात् अजिह्मगैः तौ तु क्रूरेण निहतः रक्षसा कामरूपिणः असकृतशुभदुस्तीव्रं जलं प्रस्रवणापिव अबाधप्रथमं रामः विद्धः मर्मस मार्गणैः क्रोधादिन्द्रजितादेन पुरा शक्रो विनिर्जितः रुक्ममुङ्गैः प्रसन्नः अक्रेन् अधोगतिभिराशुकैः नाराचैर् दिव्यादवत्सदन्तश्च निर्सिंहदंशैः सुरैस्तथा स वीरसेनः शिष्ये विद्यमादाय कर्मगं भिन्नमुष्टिपरिनाहं त्रिनतं सरत्नभूषितं बाणबाधान्तरे रामं पतितं पुरुषशवं स तत्र लक्ष्मणदृष्टः निराशो जीवित अभवत् रामं कमलपत्रक्षं सरपन्तपरीक्षितं शुशोच मातरं दृष्टः पतितं तरुणे तले हरयश्चापितं दृष्ट्वा सन्तापं परमं गताः स्वगाताः चक्रुषुर्घोरम् अश्रुपूरितलोचनाः तत्वीरौ पतितः शयानः तौ वानराः सम्परिवार्य दस्तुः समागतावायुसुतप्रमुख्य विषादमात्रा परमं च जग्मुः इत्यस्य श्रीमद् रामायणे वाल्मीकि आदिकाव्ये चतुर्विंशतिसहस्रकां संहितायां युद्धकाण्डे नागपाशमन्तो नाम पञ्चचत्वारिंशः सर्गः। श्री हरे नमः श्री हरे नमः श्री हरे जय जानीकान्त जय जय राम राम। श्री हरे षट्चत्वारिंशः सर्गः।
सुग्रीवाद्यानुकुशोकः तदत्याम प्रतिबिम्ब चैव वीक्षमाणा वनौकसः तत्रसु संदतः बाणिर्प्रादरो रामलक्ष्मणः पुष्पेव उबरधे देवे तदकर्मणि रक्षसे आचकामादतन्ते शमस सुग्रीवः विभीषणः नीलद्विविधं महेन्द्रश्च सुषेण कुमुदाङ्गदः दुर्नम हनुमता सात्तम अन्धशोचन्त साराघवो अशिष्टम् अन्तनिःश्वासः स्वर्णदौग परिक्लुप्तौ सरजालाचितः सत्तः शयनः सरतल्पयोः विश्वसन्तौ यदा सर्वो निश्चेष्टौ मन्दविक्रमः रुद्रस्रावदिक्ताङ्गो दामनीया विभत्वजौ तव वीरशयने वीरशयानौ मन्दचेष्टितः वेदवस्तिः परिवृतः पार्श्वव्याकुललोचनैः राघवपददृष्टः सरजाला समावृतः प्रभुः पतिता सर्वे वानरः स विभीषणाः अन्तरिक्षं निरीक्षन्त दश सर्वश्च वानरः न चैनम माया चन्नम तत्रश रावणिरणे तं तु माया प्रतिच्छन्नं मायैव विभीषणः वीक्षमाणः ततः प्रातः पुत्रमवस्थितं तम अप्रतिमकर्माणम् अप्रतित्वन्तमाहवे तदर्शान्तरितं हि वैरम वरदानात् विभीषणः तेजसा यशा चैव विक्रमेण च संयुतम् इन्द्रजत्वात्मनः कर्म तौ शयानः समीक्ष्य च उवाच परमप्रीतः श्रीकन्न सर्वणैर्दान् दोषणस्य च हस्तारो हरश्च महाबलः सायुधः मामघैर्बबाणिर्भ्रातरौ रामलक्ष्मणौ नेमः मोक्षयितुं शक्या वेदस्मादिषु बन्धनात् सर्वैरपि समागम्य षष्ठिसङ्गैः सुरासुरैः यत्कृते चिन्तयानस्य सौहार्दस्य विदुर्मम अस्पृष्टः शयनं गात्रे स्त्रियामा यादि सर्वैः कृत्स्नेयं यत्कृतिर्लङ्घनदिः वर्षं दिवाग्रा संयमगुणहरो अनर्थः सर्वेषां निगतो मया रामस्य लक्ष्मणस्यापि सर्वेषां च वनौकसां विक्रमनिष्फला सर्वैः गता सरति द्वयतः एवमुक्त्वा तान् सर्वान् राक्षसान् परिपर्श्वतः युतवानपि तान् सर्वान् ताडयामास रावणिः नीलं नवपुराहत्य महेन्द्रं च द्विविधं तथा त्रिभिस्त्रिभिरमित्रस्तथा प्रवरेषुभिः जाम्बवन्तमहेश्वास विद्वा बाणेन वक्षसि अनुमदो वेगवदः विससज्ज शरानदश गवाक्षं सर्वं चैव हत्वा त्ववाभ्य अमिलतेजसौ ताभ्यां महावेहो विज्ञातगिरि रावणिः गोलाङ्गुलेश्वरमश्चैव वालिपुत्रम् अदाङ्गतं विव्यदः बहुभिर्बाणैः त्वरमाणो अध रावणि तान् वानरवरान् वित्तः सरिर् अग्निशिखोपमिः नणादबलमस्तत्तः महासद्वत्स रावणिः दान अर्तयित्वा बाणगैः त्रासयित्वा च वानरान् प्रजहास महाबाहुर्वचनमविच्छेदमब्रवीत् शरवन्तेन घोरेण मया वृत्तौ प्रभुमुखे मया वृत्तौ चमूमुखे सहितौ प्रातरावेदौ शामयद राक्षसः एवमुक्तस्तु ते सर्वे राक्षसः कूटयोधिनः परं विस्मयमाचक्मुः कर्मणा तेन हर्षितः विनोदश्च महानादान् सर्वदा जलदोपमः अदो राम इति ज्ञात्वा रावणीं समभूजयन् निष्पन्तौ तदा दृष्ट्वा राघवो रामलक्ष्मणः असुतायम निरुश्वासो हता विद्यान्वमन्यत हर्षेण तु समाविष्ट इन्द्रजित् समितिञ्चयः प्रविवेश पुरीं लङ्घं हर्षेण सर्वरक्षसान् रामलक्ष्मणयो दृष्टः शरीरे सायकस्यते सर्वाणि चाङ्गोपाङ्गानि सुग्रीवमयमाविशत् तमुवाच परित्रस्तं वानरन्तं विभीषणः सपार्श्वपतनं दीनं शोकव्याकुललोचनम् अलं त्रासेन सुग्रीवः पार्श्ववेगो निगृह्यताम् एवं प्रायाणि युक्तानि विजयो नास्ति नैष्टिकः सशेषवाक्यतास्माकं यदि वीरः भविष्यति मोहमेधः प्रहास्यदः महात्मानो महाबलो पर्यवस्थापयात् आत्मानम् अनादं पर्यवस्थापयात्मानम्
अनादम मां च वानर सत्यधर्माभिरक्तानां नास्ति हि मृत्युकृतं भयं ये मुक्त ततस्तस्य जलक्लीन्नेन जलक्लीन्नेन पाणिनां सुग्रीवस्य शुभे नेत्रे ब्रह्ममाध्य विभीषणः ततः शरणमादाय विद्यया परितप्य च सुग्रीवे नेत्रे धर्मात्मा सुग्रीवनेत्रे धर्मात्मा स ब्रह्माद्य विभीषणः प्रवृत्य वदनं तस्य कविराजस्य धीमतः अब्रवीत् कालसम्प्राप्तम् असम्भ्रमम् इदं वचः न कालः कविराजन्तः वैक्लव्यम् अवलम्बितम् अधिस्नेह अप्यकाले अस्मिन् मरणीयो अवकल्पते तस्मात् उत्सृज्य वैक्लव्यं सर्वकार्य विनाशनम् इदं राम पुरोगाणं सैन्यानाम् अनुचिन्तयताम् अधः रक्षतम रामो यावत्संज्ञा विपर्ययः प्राप्तसंज्ञागस्तः वयं तु जमनेष्यतः नैतत् किञ्चन रामस्य च न च राममुमुष्यति न ह्यनं हास्यते लक्ष्मीर् दुर्लभा या गदायुषां तस्मात् आस्वास्य या आत्मानं फलं चास्वास्य सुगम यावत् कार्याणि सर्वाणि पुनः संस्थापयाम्यहम् एते हि पुल्लनयनाः त्रासादाहत सात्वसाः कर्णे कर्णे प्रकटितः हरयो हरिसत्तम मां तु दृष्ट्वा प्रदावन्तम् अनेकं संप्रहर्षितं त्यजन्तु हरयस्त्रासमुक्त पूर्वामिव सृजं समास्वस्य तु सुग्रीव राक्षसेन्द्र विभीषणः यत्कृतं वानरानीकं तत् समाश्वासयत् पुनः इन्द्रजित्तु महामायः सर्वसैन्य समारुधः विवेश नगरीं लङ्घ्यतरमश्चाप्युपागमत् तत्र रावणमासीनम् अभिवाद्य कृताञ्जलिः आचचक्षे प्रियं प्रत्यह निगतो रामलक्ष्मणौ पत्तपाद ततो हृष्टः पुत्रं च परिशस्वजे रावणरक्षसा मध्ये श्रुत्वा शत्रुनिपातितौ अवक्राय समुद्येनं भक्तश्च प्रीतमानसः पृच्छ्यते च यदा वृत्तं पित्रे सर्वं व्यवेदयत् यदा तो शरपन्थिनः निश्चेष्टः निष्प्रभौ कृतौ सहर्षवेग अनुगतान्तरात्मा श्रुत्वा वचस्तस्य महारथस्य स हर्षवेग अनुगत अन्तरात्मा श्रुत्वा वचस्तस्य महारथस्य यहोज्वरम दाशरथेः समुद्यतं प्रहुष्य वाचा अभिनन्दन्त पुत्रम् इत्यस्य श्रीमद् रामायणे वाल्मीकिआदिकाव्ये चतुर्विंशतितमं संहितायां युद्धकाण्डे सुग्रीवाद्य अनुशोको नाम शतचत्वारिंशत् सर्गः श्री हरि नमः श्री हरि नमः श्री हरि नमः जय जानिकान्तस्मरणं जय जय राम राम सप्तचत्वारिंशत् सर्गः नागपत्र रामलक्ष्मणप्रदर्शनम् प्रतिप्रविष्ट लङ्कां तु दुर्हृदात्ते रावणात्मजे राघवं परिवार्यार्थः अरक्षरवाणरशवः हनुमान् अङ्गद नीलः सुषेण कुमुद नरः गजो गवाक्षो गवयः सर्वकान्तमादनः जाम्बवान् ऋषभस्कन्धः नृम्ब सदबली कृतुः यूढानिगाश्च यत्तस्य द्रमाणादाय सर्वतः वीक्षमाणा दिशः सर्वस्य दिर्यगोत्वं च रावणः तृणेष्वविच्य चेष्टत्सु राक्षसा इति मे निरे रावणश्चापि सम्पृष्टो विसृज्येन्द्रजितं सुदम् आजिहाव तदसेदा रहिक्षाक्षिणी राक्षसीस्तदा राक्षस्यस्त्रिजडा चैवः शासनात् समुपस्थिताः तावुवाच ततो हृष्टो राक्षसी राक्षसाधिपः कदा इन्द्रजिता आज्ञातः वैदेह्य रामलक्ष्मणो पुष्पकं च समारोप्य दर्शयत्वं हलोरणे यदाश्रयात् अवष्टप्ता नय माम् उपतिष्ठति अस्मान् भर्ता सह भ्रातृः निरस्तो रावणमूर्तनि निर्विसङ्गा निरत्युक्तः निर्वेक्षा च मैथिली माम् अवस्थास्यते सीता सर्वाभरणभूषिता अद्यकालवसम्प्राप्तं रणे राम स लक्ष्मणं स्ववीक्ष्यः विनिवृत्ताशा सान्यं गतिमपश्यति निरवेक्षः विशालक्षी माम् उपस्थास्यते स्वयं तस्य तत्वचनं श्रुत्वा रावणस्य दुरात्मनः राक्षस्यस्तदेत्युक्त्वा जग्मन्वै यत्र पुष्पकं तदा पुष्पकमादाय राक्षस्य रावणाज्ञया अशोकमणिकास्तमत्तां मैथिलीं संवाणयन्
ताम् आदाय राक्षस्योः भद्रशोकपराजिताम् सीताम् आरोपयामासुर्विमानं पुष्पकं तदा ततः पुष्पकम् आरोप्य सीतां त्रिचर्या सह जग्मुः दर्शयितुम् तस्य रसे राक्षस्य रामलक्ष्मणः रावण अहारयल्लङ्गाम पताकाध्वजमालिनीम् प्रागोषयते पृष्ठस्थः लङ्कायां राक्षसे स्पजः राघवलक्ष्मणश्चैव हता इन्द्रजितारणे विमानेनाभिसीदातुः गत्वा त्रिचर्या सह तदर्शवानराणं तु सर्वं सैन्ये निपातितं प्रहृष्टमनसाश्चाभिः तदर्श पिशिदासनामन् वानरां चापि दुर्गाद्दान रामलक्ष्मणं पश्वतः तदर्शिता तदर्शो बहु शयानः सरदर्पयोः लक्ष्मणं चापि रामं च यशं सर्वेदौ व्यत्यस्तकवच विरह विप्रवृत्त शरासनौ सायगैर्छिन्न सर्वाङ्गो सरस्तम्भमयो क्षिदौ तादृष्टः प्रादुः तत्र तादृष्ट्वा प्रादुः तत्र वीरः स पुरुषस्तपौ शयन पुण्डरीकाक्षः कुमारौ इव पावके सरदर्पकलो विरहो तदा बोधो अनर्षभः दुःखार्थ सुप्रसमसेतः सुचिरं विरलाभः पत्तरम् अनवद्याङ्हि लक्ष्मणः चासिते क्षणा यक्षपांशुष वेष्टन्तु रुरोधजनकात्मजा सा बाष्पसौभाभिहता समीक्षितौ प्रादुः देवसमप्रभावौ विदक्रियन्ते निगमः तयोः स दुःखान्विता वाक्यमिदं जगात् इत्यस्य श्रीमद् रामायणे वाल्मीकि आदिकाव्ये चतुर्विंशति सकसिकां संहितायां युद्धकाण्डे नागपत्र राम लक्ष्मण प्रदर्शनं नाम शब्दचत्वारिंशदर्गः श्रीरामः जय जाणिकान्तस्मरणं जय जय राम राम अष्टचत्वारिंशदर्गः सीतास्वासनं वार्तारण्यहरं दृष्ट्वा लक्ष्मणं च महाबलं वरलाभप्रशंसेतः कर्णं शोककर्षिता ओचलक्षणिनो ये मां बुद्धिं ये विदवेदिच्च यात्य सर्वे हदे रामे ज्ञानिनो अन्ततवादिनः यज्वनमहिषं ये वामुचु पत्नीं च शत्रुनः यात्य सर्वे हदे रामे ज्ञानिनो अन्ततवादिनः ओजसं श्रवणे ये मामत्वजः कार्तान्तिका शुभां ते अद्य सर्वे हते रामे ज्ञानिनो अन्ततवादिनः वीरपार्थिवपत्नीत्वं ये दन्द्येति क्षमां विदुः ते अद्य सर्वे हते रामे ज्ञानिनो अन्ततवादिनः इमानि खलु पत्पन्हि पादयोज्यैः किलस्त्रियः आदिराज्ये अभिशिष्यन्ते नरेन्द्रैः पदिभिः सह वैदव्यं यान्ति यैः नाजिः अलक्षणैर्भाग्य दुर्लभाः नात्मनस्तानि पश्यन्ति हतलक्षणाः सत्यनामानि पद्मानि स्त्रीणां मुक्तानि रक्षणैः तान्यत्य निखते रामे विद्युतानि भवन्ति मे केशा सूक्ष्मा समा नीला प्रभो च सङ्कते मम तत्ते चारमशे लङ्घे स्तन्दाश्च आविरला मम सङ्केते खलु पादः गुल्पावूरु च मे विच्छितौ अनुरत्तनः स्निग्धः रामश्च अङ्गुलयो मम स्तनः चाविरलव वीणौ ममेमः भक्नचुगौ भक्नचत्सङ्किनी नाभि पार्श्वरस्काश्च मे चिताः मम अनः मणिनिभं मृदुन्य अङ्गरुहाणि च प्रतिष्ठितं तादृशवीर मामूचुः सुपलक्षणां समक्रयमच्चित्रं पाणिपादं च वर्णवतं वर्णदत्ते मन्दस्मितेत्येव च मां कन्यालक्षणिनो विदुः आदिराज्यः अभिषेको मे ब्राह्मणैः परिलासः उदान्तकुशलैरुक्तं तत्सर्वं
यदि कृतं स्वादयुक्तः जनस्थानं प्रवृत्तिमुपलभ्य च त्यक्त्वा सागरमक्षव्यं तादृव गोष्पदे हदौ अणुवारुणम् आग्नेयम् ऐन्द्रमा वायव्यं ये च आश्रमब्रह्मसरश्चैव राघवो प्रत्यपत्यताम् अदृश्यमानेन रणेहमायः वासवो मम ममः नादवनादायाम निहृव रामलक्ष्मणः न हि दृष्टिपदं प्राप्तिः राघवस्य रणे रिपुः जीवनप्रति निवर्त्येदः यद्यपि स्यान् मनोजः न कालस्य अधिभारः अस्ति कृतान्तस्य सुदुर्जयः यत्र राम सह प्राप्तः सेदे इति निपादितः न शोचामि तदा रामं लक्ष्मणं च महाबलं नात्मानं धरणे एवं भावि यदा स्वस्रं तपस्विनीं साणचिन्तयते नित्यं समाप्तः गतमागतं कदा द्रक्ष्यामि सीतं च लक्ष्मणं च सदागमं परिदेवयमानां तां राक्षसी त्रिजडा प्रवृत्ति मा विषादं तदा देहि भर्तायं तव जीवति कारणानि च वक्ष्यामि महान्ते सदृशानि च एते महोज्जीवतो देवी प्रातः रामलक्ष्मणौ न हि कोपपरिदानि हर्ष पर्युत्सुकानि च भवन्ति यदि योधः मुखानि हि निगते पदौ इदं विमानं वैदेहि पुष्पकं नामतः दिव्यं तं दारयेनैवं त्यज्यदहो तद्जीवितौ हतवीरप्रधाना हि हतोत्साह निरुत्यमा सेनः प्रमदि सङ्ख्येषु हतकर्णे नौर्जले इयं पुनरसम्प्रान्ता निरुत्युक्ता तरस्विनी सेना रक्षसि कागस्तः मया प्रीत्या निवेदितौ सात्वम्बव सुग्रीव श्रीविशक्तः हनुमानिः सुगोतैः अहदौ पश्यं कागस्तव स्नेहात् एतत् स्नेहादे त्वरवीमिते आन्ध्रं नक्तपूर्वं मे न च वक्ष्ये कदाचन चारित्रसुखशीलत्वात् प्रविष्टासि मनो मम नेमं शक्तिः रणे चेदं चेन्द्रभिसुरासुरैः तादृशं दर्शनं दृष्ट्वा मया चावेदितं तव इदं च समहच्छिन्नं शनैः पश्यस्व मैथिली नं संज्ञामप्युभावेदौ नैव लक्ष्मीं विमुञ्चति प्रायेण गतसत्त्वानां पुरुषाणां गदायुषां दृश्यमानेषु वक्त्रेषु परं भवति वैकृतं ध्वजशोकं च मोहं च दुःखं च जनकात्मजः रामलक्ष्मणयोरर्थे नाद्यः शक्यमजीवितं श्रुत्वा तु वचनं तस्याः सीतः सुरसुधा प्रदाञ्जलिर् उवाचेदम् एवम् अस्त्विति मैथिली विमानपुष्पकं तत्तु सन्निपत्य महोनो जपं दीनात्रिचडया सीता लाङ्गाम् एव प्रवेशिता तदस्त्रिचडया सार्धं पुष्पकात् अवरुह्य सा अशोकमणिकाम् एव राक्षसीभिः प्रवेशिता प्रवेश्य सीता बहुवक्षुषण्डां तां राक्षसेन्द्रस्य विहारभूमिं सम्प्रेक्ष्य सञ्चिन्त्य च राजपुत्र परं विषादं समुवाचकाम इत्यस्य श्रीमद् रामायणे वाल्मीकि आदिकाव्ये चतुर्विंशतिसहस्रं संहितायां युद्धकाण्डे सीता आश्वासनं नाम अष्टचत्वारिंशः सर्गः श्रीहरे नमः। जय जय वाणिकान्तस्मरणं जय जय राम राम। एकोनपञ्चाशत् सर्गः रामनिर्वेदः घोरेण सरदपत्ने वन्तेन बद्धः दशरथात्मजौ यस्य सन्तौ यथा नखौ शयानः रुद्रोक्षितौ सर्वे ते वानरश्रेष्ठः स सुग्रीवः महाबलः परिवार्य महात्मानः तस्थौ शोकपरिप्लुताः एतस्मिन् अन्तरे रामः प्रत्युत्थित वीर्यवान् स्थिरात्पात् सत्त्वयोगाश्च सरैः सन्धानितो अभिधन् ततो दृष्ट्वा रुद्रम विषण्णं गाढम् अर्पितं प्रातरं दीनवदनं पद्यते वै दादुरः किं न मे सेतया कार्यं किं कार्यं जीवितेन वा शयानं जो अद्य पश्यामि प्रातरं यदि निश्चितं शक्या सीता समानारिः मध्यलोके विचिन्वता न लक्ष्मणसमोदातः सचिव सामरायिकः फलत्यक्ष्यामि अहं प्राणन् वानराणां तु पश्यताम् यदि पञ्चत्वम् आवनः समित्रानन्दवर्तनः किं न वक्ष्यामि कौसल्यां मातरं किं न कैकेयीं
कदम्बम समितं च पुत्रदर्शनलालसां विभत्समेवमानं च क्रोशन्तीं कुररीं इव कदम् आश्वासयिष्यामि यदि यास्यामि तं विना कदम् वक्ष्यामि शत्रुघ्नं भरतं च यशस्विनं मया सह वनं यादव विना तेन गतः पुनः अवालम्बं न शक्ष्यामि सोढं वद सुमित्रया इहैव देहं त्यक्ष्यामि न हि जीवितमुत्सहे दिङ्मम दुष्कृतकर्माणम् अनार्यं यत्कृते रसौ लक्ष्मणपैदस्यैर्हे सरतल्पे गदासुवत् गदासुवत् त्वं नित्यं सुविषन्नम माम् आश्वासयसि लक्ष्मणः गदासुनाद्य सप्तोषे माम् आत्मम् अभिभाषितं येन अद्य निखदयुक्ते राक्षसा विनिपातिताः तस्याम् एव शितोर्वीरः स छेदे निखितपरिः शयानः सरतल्पे अस्मिन् स शोणितपरिप्लुतः सरजालिश्चितो बाधे भास्करो हस्तमिव व्रजन् बाणाभिहतमर्मत्वान्न शक्नोति अभिभाषितं रुचः चाप्लुवद अप्यस्य दृष्टिराखेन सूच्यते यदैव मां वनं यान्तम् अणुयातमहाच्युतिः अहम् अप्य अणुयास्यामि तथैवैनं यमक्षयम् इष्टपन्तजनो नित्यं मां च नित्यमनुव्रतः यमामत्य वद अवस्थां ममाणात् यस्य दुर्नयैः सुरिष्टेनाभिवीरेण लक्ष्मणेन न संस्मरे परशं विप्रियं वाभिशापितं तु कदाचन सज्जैकवेगेन पञ्चबाणशतानि यः विश्वस्त्रेषु अधिकस्तस्मात् कार्तवीर्याश्च लक्ष्मणः अस्त्राणि यो हन्याश्च चक्रस्यापि महात्मनः स्व अप्यमूर्ण्याम् अधसेदः महार्षशयनोचितः तस्य मिथ्या प्रदत्तं न प्रवक्ष्यति न संशयः यन्मया न कृतो राजः राक्षसः न विभीषणः अस्मिन् मुहूर्ते सुग्रीवः प्रदियादमिदो आश्वसि मत्वा हीनं मया राजन् रावणो अभित्रवेद्बलिः अङ्गदं तु पुरस्कृत्य ससैन्य स सुहृज्जनः सावरन्तर सुग्रीव नीलेन च नलेन च कृतं हनुमदा कार्यम् एतद् दुष्करं रणेः रक्षराजेन दुष्यामि हे कोलाङ्गुलादिपेन च अङ्गदेन कृतं कर्म महेन्द्रेण त्रिविधेन च युद्धमकेसरिणा सङ्ख्ये घोरं सम्पाद्य न कृतं रवियेन भवाक्षेण सरभेण गजेन च अन्यश्च हरिभिर्युत्तम वदत्ते तक्तजीवितैः न चाधिक्रमिदं शक्यं दैवं सुग्रीवमानुषैः यदि शक्यं वयस्येन सुहृदा च परन्दव कृतं सुग्रीव तत्सर्वं भवता धर्मवीरुणा मित्रकार्यं कृतमिदं भवद्भिर्वानरसभाः अनुज्ञाता मया सर्वे यथेष्टं गन्तुमर्हत सुश्रीवस्तस्य ते सर्वे वानरा परिदेवनं वर्तयां सकृदश्रूणि यत् हि कृष्णे तरेक्षणाः ततः सर्वाणि अनेकानि स्थापयित्वा विभीषणः आजगाम गदा बाणे त्वरितो यत्र राघवः तं दृष्ट्वा त्वरितं यान्तं नीलाञ्छनशयोपमम् वाणरातुतृभः सर्वे मन्यमानास्तु रावणीं निश्चष्टव विगतज्ञानव रणरेण समुक्षितौ शयान सरदर्पस्थौ द्रष्टुमायात् विभीषणः तं राक्षसेन्द्रात्मज शङ्कया ते निपातितौ राजसुतौ च दृष्ट्वा विभीषणं व्यतिरेच्य दृष्ट्वा मेघा यदा वायुहदा
प्लवङ्कमाः इत्यस्य श्रीमद् रामायणे वाल्मीकि आदिकाव्ये चतुर्विंशतिसहस्रं संहितायां युद्धकाण्डे रामनिर्वेदो नाम एकोनपञ्चाशत् सर्गः। श्रीहरिनमः। जय जानिकान्तस्मरण जय जय राम राम। पंचाशत् सर्गः। नागपाश विमोक्षणं ஐம்பதாவது சர்க்கம் நாகபாசத்துலேருந்து விடுபடுறது இந்த சர்க்கம் படிக்கலாம். ஸ்ரீ ஹரிய நம ஸ்ரீ ஹரி ஸ்ரீ ஹரிய நம. ஜெய ஜானிகாந்த ஸ்மரண ஜெய ஜெய ராம ராம. பஞ்சாசத் சர்க்கः नागपाश विमोक्षणम्. अधोवाच महातेज हरिराज महाबलः किमिजम वेदितासेनः मूढवादेव नौज्जले सुग्रीवस्य वचः श्रुत्वा वाणिवत् अङ्गद अब्रवीत् नक्तं पश्यामि रामं च लक्ष्मणं च महाबलं सरजालाच्छिदः वीरा बभूव दशरथात्मजौ शरतभ्यः महात्मानः स्वयाणौ रुद्रक्षितौ अदा प्रयुक्तवाणरं च सुग्रीवः पुत्रमङ्गदं न अणिमुत्तम् इदं मन्ये वैविधव्यं वयेन तु विषण्णवदना ह्येदः तक्षप्रहरणादिशः प्रबलाः प्रबलायन्ति हरयस्त्रासद् उद्बुल्ललोचनाः अन्योन्यस्य न लज्जन्ते निरीक्षन्ति पृष्ठतः विप्रकर्षन्ति चान्योन्यं प्रतिदम लङ्घयन्ति च एतस्मिन् अन्धरे वीरः गदापाणिविभीषणः सुग्रीवं वर्तयामास राघवं च जयाशिषा विभीषणं च सुग्रीवः दृष्ट्वा वानरभीषणं वृक्षराजं समीपस्थं जाम्बवन्तम् उवाचः विभीषण अयम सम्प्राप्तः यं दृष्ट्वा वानरषभः व्यत्रवन्ति परित्रस्ता रावणात्मज शङ्कया शीघ्रमेतान् सुसंत्रस्तान् बहुधा विप्रदावितान् पर्यवस्थापयाहि विभीषणम् उपस्थितं सुग्रीवेनैव मुक्तस्थः जाम्बवान् वृक्षपार्थिवः वानरान् स्थापयामास सन्निवृत्य प्रतापतः ते निवृत्ता पुनः सर्वे वानराः त्यक्तव सम्प्रमाः वृक्षराजवशः तं च दृष्ट्वा विभीषणस्तु रामस्य दृष्ट्वा गात्रं सरिश्चरदं लक्ष्मणस्य च धर्मात्मा बभूव व्यदितेन्द्रियः जलकृन्नेन हस्तेन दयोर्नेत्रे प्रमृज्य च शोकसंपीडितमनः विललाप च इमौ तव सत्त्वसम्पन्नः विक्रान्तौ हृदयसंजिघव इमम् अवस्थां गमितौ राक्षसे कोटियोधिभिः पादपुत्रेण मेधेन दुष्पुत्रेण दुरात्मना राक्षस्या जिह्वयः पुत्या चालितौ ऋजुविक्रमौ शरीरिमावलं यत्तः रुद्रेण समुक्षितौ वसुधायामिमं सुप्तः दृश्यते शल्यगाविव यजमुपाश्रित्यः प्रतिष्ठः काङ्क्षितः त्वया तावुः देहनाशाय प्रसुप्तौ पुरुषशवौ जीवन्नत्य विपन्नो अस्मि अष्टराज्यमनोरथः प्राप्तमां प्रतिज्ञस्य रिभुः सकामो रावणकृतः एवं बलवमानं तम परेश्वर्य विभीषणं सुग्रीवः सत्त्वसम्पन्नं हरिराजाप्रवेदितं राज्यं प्राप्स्यामि रामं राज्यं प्राप्स्यसि तन्मुक्तः लङ्काय नात्र संशयः रावणसह पुत्रेण स्वकामं नेह लप्स्यते न रुजा पीडिता वेदौ उभौ राघवलक्ष्मणः त्यक्त्वा मोहं वदिष्येते सुगणं रावणं रणे कामेन सान्त्वयत्तत् समाश्वास्य च राक्षसं सवे सुषेणं स्वसरं पार्श्वे सुग्रीवस्तम् उवाचः सह हरिगणैर्दत्तसंज्ञौ हरिन्तमौ काच्यत्वं प्रादरो गृह्य किष्किन्धां रामलक्ष्मणौ अहं तु रावणं हत्वा सपत्नं सहबान्धवं मैथिलीम् आनयिष्यामि शक्रो नष्टामिव श्रियं क्षत्वैदत्तमानजं तस्य सुषेण
वाक्यमप्रत्य देवा सर्वमहच्चित्तम् अणुबोधं सुधारणं तदा स्मदानः देवान् सरसंस्पर्श्य गोविदाः रजक्षः शस्त्रविदुषं चालयन्तो मुहुर्मुहुः दानार्दन नष्टसंज्ञाश्च पराशंश्च बृहस्पतिः विद्याभिर्मन्त्रयुक्ताभिर्रोषधीभिश्चिकित्सति औषधानि यानयितुं क्षीरोदं यान्ति सागरं जपेन वानरं शीघ्रं सम्पादि पणसातयः परयस्त विजानन्ति पार्वतीस्तमहोषधिः सञ्जीवकरणी दिव्यां विसल्यां देवनिर्मितां चन्द्रस्य नाम द्रोणस्य क्षीरोदः सागरोत्तमः अमृतं तत्र मदिदं तत्र ते परमौषधि सञ्जीवकरणीं दिव्यां वैशल्यं देवनिर्मितां चन्द्रस्य नाम द्रोणस्य क्षीरोदः सागरोत्तमे अमृतं यत्र मदिदं तत्र ते परमौषधि द्वे तत्र निहिरे देवः पर्वते परमौषधि अयम वायुसुतो राजन् हनुमः तत्र गच्छतु एतस्मिन् अन्तरे वायुर्मेघंश्चापि स विच्युतः पर्यस्यन् सागरद्वयं कम्पयन्निव मेदिनीं महता पक्षपातेन सर्वाद्वीव महत्तृमः निवेदिर्वक्त्रमिदप समूला लवणाम्बसी अपूर्ण्य पन्नकस्त्रस्ता भोगिनस्तत्र वासिनः शीघ्रं सर्वाणि यातांसि जक्मुश्च लवणार्णवम् ततो मुहूर्ताद् गरुडं वैनदेयं महाबलं बाणद तत्र सर्वैः ज्वलन्तमिव पावकं तमागतम् अभिप्रेक्ष्य नाकस्ते विप्रतुः यैस्तौ तत्पुरुषवत्तः सरभूते महाबलौ तदा सुवर्णकागस्थौ दृष्टः प्रत्यभिनन्दितः विमर्श च पाणित्यामुखे चन्द्रसमप्रभे वैनतेयेन संसृष्टस्तयो संरुरुहुर्बभूर्णाः सुवर्णे च तनुस्निग्धे दयराशु बभूवधुः देजविद्यं बलं च वोच उत्साहश्च महागुणः प्रदर्शनं च वृत्तिश्च स्मृतिश्च त्रिगुणा तदयोः तावत्ताव्य महावीर्यो गरुडो वासवो भूमौ तावत्ताब्ज महावीर्यो गरुडो वासवो भूमौ उभौ सस्वजे पृष्टौ रामश्चैनम् उवाच भवत्प्रसादात् व्यसनं रावणिप्रभवं महत् आवामिह व्यधिक्रान्त पूर्ववत् वर्णौ कृतौ यथा तादम दशतम यथा च पितामहं तदा भवन्तम् आसाद्य हृदयं मे प्रसीदति को भवन् रूपसम्पन्नः दिव्यशुक्राणुलेपनः वसाणो विरजे वस्त्रे दिव्याभरणभूषितः तमुवाच महातेज वैनदेय महाबलः पदत्रिराज प्रीतात्मा अश्वपद्या कुलक्षणः अहं सखाते कागस्थः प्रियप्राणे प्राणो बहिश्चरः गदत्पाणिः सम्प्राप्तः युगो साह्यकारणात् असुरा वा महावीर्य दानवा वा महाबलाः स्वराश्चापि स गन्धर्वा पुरस्कृत्य नेमं मोक्षयितुमशक्तः सर्वन्तं सुतारणं मायाबलात् इन्द्रजिता निर्मितमशत्रुरकर्मणा एतेनः गात्रव्ययास्तीक्ष्णा दंष्टा ऋषल्पणा रक्षो माया प्रभावेन शरा भूत्वा तदाश्रिताः सभाख्यश्चासि धर्मक्ते राम सत्यपराक्रम लक्ष्मणेन सह प्रात्रा समरे रिपुगादिना एवं सत्त्ववृत्तान्तं तरमाण अहमागतः सहसा युवयो स्नेहात् सहित्वम् अनुपालयन् मोक्षितश्च महाघोरात् अस्मात् सायकबन्धनात् प्रमादश्च न कर्तव्यो इवाभ्यां नित्यमेव हि
प्रहृत्य राक्षसा सर्वे संक्रामे गूढ़योधनः सूराणाम शुद्धभावानां भवदामाध्यमं बलं तन्न विश्वसिद्धव्यम व राक्षसाणां रणजिरे एते नैवोपमानेन नित्यं जिह्मा हि राक्षसः एवमुक्त्वा तदा रामं सुवर्णसो महाबलः परिष्वज्य सुहृत् स्निग्धमा प्रष्टुम् उपचक्रमे सखे राघव धर्मज्ञ विपणामपि वत्सल अत्यानित्यादिमिच्छामि गमिष्यामि यदा गदम् अशुकौतूहलं कार्तिक सखित्वं प्रति राघव यदकर्म रणे वीरः सखित्वम् अनुवेत्स्यसि बालवृत्तौ अशेषं दोर्लङ्घं कृत्वा शिरोर्भिः रावणं च रिपुं हत्वा सीतं समुपलक्ष्यसे इत्यमुक्त्वा वचनं सवर्णः शिखरक्रमः रामं च गिरिजं दृष्ट्वा मध्ये देशं वनौ वसम् प्रदक्षिणं ततः कृत्वा परिष्वज्य च विद्यमान जहामाकाशमाविश्य सुवर्णपवनो यथा विरजः राघव दृष्ट्वा तदा वाणरयूथवाः सिंहनादं ततः एतत् गाङ्गूलान् तुत्रुवस्तदा फलोबैर्हि समाजग्नुर्मृदङ्गांश्चाप्यानादयन् तत्मुः सङ्गान् सम्प्रहृष्टाः श्रीणन्त्यपि यदा पुरं तत्मुः सङ्गान् सम्प्रहृष्टाः श्रीणन्त्यपि यदा पुरम् आस्फुट्य विक्रान्ता वानरा नखयोधिनः ध्रुवान् उत्पद्य विविधस्तस्तु शतसहस्रशः ऋषुजन्तु महानादस्त्रासयन्तो निशाचरान् लङ्गात्पारान् उवाजग्मुर् योत्तुकामाः प्लवङ्कमाः अधस्तु भीमस्तमलो निनादो बभूव शाखं मृगयूतपानां क्षये निदागस्य यदा गणानां नादसुभीमां क्षये निदागस्य यथा गणानां नादसुभीमो नदतां निशीते इत्यस्य श्रीमद् रामायणे पदस्तु भीमस्तमुलो निनादो बभूव शाखां मृगयूतपानां क्षये निदागस्य यदा गणानां नादसुभीमो नदतां निशीते इत्यस्य श्रीमद् रामायणे वाल्मीकि आदिकाव्ये चतुर्दशसहस्रं संहितायां युद्धकाण्डे नागपाशविमोक्षणं नाम 50 सर्गः। श्री हरे नमः। जय जानकीकान्तस्मरण। जय जय राम राम। राम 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 राम। श्री हरे नमः। एकपञ्चसर्गः। धूम्राक्षाभिषेणं देशं सुतुमूलमशब्दं वानराणां तदस्मिनं नत्ततं राक्षसैः सात्तं तदा शुश्राव रावणः। श्री हरे नमः। श्री हरे नमः। श्री हरे नमः। जय जानकीकान्तस्मरणं। जय जय राम राम। सीतापते राम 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 ராம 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 ராம். 7வது நாள் பூர்த்தி ஆகுது. 50வது சர்க்கம் வரைக்கும் யுத்த காண்டத்தில் 50வது சர்க்கம் வரைக்கும் நம்ம பூர்த்தி பண்ணியிருக்கோம். அப்புறம் 51வது சர்க்கத்துலேருந்து 8வது நாள் நாம் பாராயணம் பண்ண வேண்டும். சரி, இப்போ மங்கள ஸ்லோகம் சொல்லி பூர்த்தி பண்ணிப்போம். சரி. ஸ்வஸ்தி பிரஜாப்திய பரிபாலயந்தாம் ஞாயேன மார்கேன மகிமகிஷாः गोब्राह्मणेभ्यः शुभमस्तु नित्यं लोकाः समस्ता सुखिनो भवन्तु। काले वर्षति पर्जन्य पृथिवी सस्यशालिनी देशोऽयं शोभरहितो ब्राह्मणाः सन्तु निर्भयाः अपुत्रा पुत्रिणः सन्तु पुत्रिणः सन्तु पौत्रिणः अदना सतना सन्तु जीवन्तु सततं सदं
चरितं रघुनाथस्य शतकोटि प्रवेस्तरं एकैकमक्षरं प्रोक्त महापादकनाशनं शृण्वन् रामायणं भक्त्या यः पादं पदमेव वा स याति ब्रह्मणः स्थानं ब्रह्मणा पूज्यते सदा रामाय रामभद्राय रामचन्द्राय वेदसे रघुनाथाय नाथाय सीताय पतये नमः यन्मङ्गलं सहस्रक्षे सर्वदेव नमस्कृते वृत्रनाशे समभवत् तद्दे भवतु मंगलम कौशलेन्द्राय महनीय गुणात्मने चक्रवर्ती तनुजाय सार्वभौमाय मंगलम यन्मंगलम सुवर्णस्य बलदा कल्पयत् पुरा अमृतं प्रार्थयानस्य तद्दे भवतु अमृतोत्पादने तैत्नदो वज्रतरस्य यत् आदितिर्मंगलम तत्प्रादा तद्दे भवतु त्रीन् विक्रमान् प्रक्रमद विष्णुरमित तेजसः यदासीन् मंगलम राम तद्दे भवतु तदवत्सागरद्वीपा वेदालोका दशश्चदे मंगलानि महाबाहो दिशन्तु तव सर्वदा कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावत् करोमि यत् सकलं परस्मै नारायणाय यदि समर्पयामि सर्वं श्रीरामार्पणमस्तु। आंजनेय स्वामी की जय। जय श्री जानकीकांत स्मरण जय जय राम राम गोपिका जीवन स्मरण गोविंदा गोविंदा हर हर नम पार्वतीपति हर महादेव सिद्धि विनायक स्वामी की जय। आंजनेय स्वामी की जय। श्रीमद् वाल्मीकि रामायण की जय। श्रीमद् वाल्मीकि भगवान की जय। आंजनेय स्वामी की जय। जय सिद्ध जय आंजनेय स्वामी की जय। जय सीताराम जय सीतापति राम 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 श्री राम नाम सिंह की जय। राम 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 राम